गुरुभ्यो आचार्येभ्यो नमः। केंद्रीय संस्कृत विश्वविद्यालयस्य जयपुर परिसरे आयोज्यमाने व्याकरण शास्त्र प्रशिक्षण वर्गे भवतां स्वागतम् अभिनंदनं च व्याहरामः। इदम् अस्माकं विशिष्ट व्याख्यानस्य अस्ति सत्रं। विशिष्टं व्याख्यातुं भवन्तः उपस्थिताः सन्ति, इतः अस्माभिः भवतां स्वागतं व्याहर्यते। अहम् अस्य वर्गस्य संयोजक महोदयं विद्वांसं वैयाकरणं प्रोफेसर विष्णुकांत पांडे महोदयं सादरं प्रार्थयामि यत् आचार्याणां वाचिकं स्वागतं व्याहरन्तु इति। मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। परम सम्माननीयाः अद्यतनयुगस्य ऋषयः इदानीम् अस्माकं समेषां सौभाग्यात् सम्प्राप्ताः सन्ति। गौतमी विद्यापीठस्य आंध्र प्रदेशस्थस्य महान्तः आचार्याः नैकशास्त्रेषु वैदुष्यम् आदधानाः आचार्याः एते आचार्य गोपाल कृष्ण शास्त्रीवर्याः गुरुकल्पाः अत्र तावत् अस्माकं समेषां मार्गदर्शनं विधातुम् अत्र समुपस्थिताः वर्तन्ते। बारं अहं सर्वान् छात्रान् प्रतिब्रवीमि यत् भवतां समेषां महत् सौभाग्यमस्ति यत् अस्मिन् शास्त्र प्रशिक्षण वर्गे ये तावत् अध्यापकाः अध्यापयितुं समागच्छन्ति, ये च अत्र तावत् विशिष्टं व्याख्यानं दातुम् अत्र आचार्याः समागच्छन्ति, ते तावत् नैकशास्त्रेषु वैदुष्यम् आदधानाः आचार्याः वर्तन्ते। नैकशास्त्रेषु तेषां अतीव श्रमः विद्यते। तादृशाः आचार्याः अत्र समागत्य भवन्तं सर्वं भवतः सर्वान् पाठयन्ति, विशिष्ट उद्बोधनेन तथा च तोषयन्ति। तथैव अद्यतनयुगस्य ऋषयः साक्षात् ऋषयः एव, यतोहि अध्ययनं तपः इति अस्माकं समेषां श्रुतौ विद्यते। अतः तादृशाः ऋषयः अथ च महाभाष्ये यानि विशेषणानि प्रदत्तानि सन्ति परावरज्ञाः विदितवेदितव्याः अधिकतया तथ्याः तानि सर्वाणि अपि विशेषणानि आचार्येषु अद्य ये आचार्याः विशिष्टं व्याख्यानं दातुं समागताः सन्ति ते आचार्याः गुरवः गोपालकृष्ण शास्त्री गुरुवः अत्र तावत् समागताः सन्ति। तत्र भवताम् अस्माकं कुलपति पक्षतः कुलपतिवर्याणां पक्षतः अथ च अस्माकं निदेशक पक्षतः परिसर पक्षतः स्वपक्षतश्च हार्दिकं स्वागतम् अभिनन्दनं करोमि तथा प्रणतिपूर्वकं हार्दिकं स्वागतम् अभिनन्दनं करोमि। आचार्याणाम् इदानीं साक्षात् एव स्वागतं प्रकल्प्य अभिनन्दनं च विधाय भवताम् अत्र तावत् स्वागत वस्तूनि अत्र वर्तन्ते। पश्चात् पृच्छते यतोहि साक्षात् अत्र भवन्तः अत्र तावत् न वर्तन्ते, इतः तावत् तानि वस्तूनि अवश्यमेव प्रेष्यन्ते। अतः इदानीं साक्षात् एव गुरुं प्रति आचार्य गोपालकृष्णवर्यान् प्रति गच्छामि यत् स्व आशिषा अस्मान् सर्वान् तोषयन्तु, अस्मान् सर्वान् तावत् उद्बोधयन्तु। इदानीम् आचार्याः गुरुकल्पाः आचार्य गोपालकृष्ण शास्त्रीवर्याः। प्रणामाः। श्री गुरुभ्यो नमः। वागीशाद्या स्वमनसः सर्वार्थानाम् उपक्रमे यं नत्वा कृतकृत्या स्युः तं नमामि गजाननम्। श्री लक्ष्मीरमणं नौमि गौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते। येनाक्षरसमाम्नायमधिगम्य महेश्वरात्
कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्च अज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ओं नमः पाणिनि कात्यायन पतञ्जलिभ्यः शब्दविद्या संप्रदायकर्तृभ्यः वंशऋषिभ्यः नमो महद्भ्यो गुरुभ्यः। सर्वेभ्यः नमस्काराः। प्रथमतः केन्द्रीय संस्कृत विश्वविद्यालयस्य जयपुर परिसरस्य कुलपतिवर्येभ्यः तत्रत्य विद्वद्भ्यः अध्यापकेभ्यः सत्रस्याश्च निर्वाहकेभ्यः विशिष्य अत्र उपस्थितेभ्यः विष्णुकान्तपाण्डे महोदयेभ्यश्च सादरं नमस्कारान् समर्पयामि। अस्माकं महत् सौभाग्यं व्याकरणशास्त्रस्य प्रशिक्षणवर्गः आयोज्यते इति। एतावन्तं कालम् अध्यापनाय विधिविद्या छात्रेषु व्याकरणविषये श्रद्धां नितराम् अभिवृद्धिपूर्वकं संशोध्य तत्र तेषां श्रद्धा यथा स्यात् तथा व्याकरणशास्त्रीय वैशिष्ट्यं व्याकरणशास्त्रप्रमेयं च तेभ्यः उद्बोधनार्थम् इदं सत्रम् आयोज्यते। अत्र च प्रथमतः अजन्ता पुल्लिङ्ग स्त्रीलिङ्ग नपुंसकलिङ्ग प्रकरणेषु एवं प्रौढमनोरमाशब्दरत्नयोः इदं सत्रम् आयोज्यते इति च श्रुतं मया। तत्र अर्थवत् इति वर्तते। प्रथमतः सूत्रमेव अर्थवद् अधातुर् अप्रत्ययः प्रातिपदिकम् इति सूत्रेण खलु आरम्भः अजन्तपुल्लिङ्गस्य प्रकरणस्य। अर्थवद् अधातुर् अप्रत्ययः प्रातिपदिकम् इत्यत्र अर्थवत्वं कथम् इति यः पाठः कृतः अर्थवत् इति मतुप्रत्ययान्तं रूपम् प्रशंसायां मतुः एकार्थीभावेन लौकिके प्रयोगे प्रसिद्धत्वं च प्रशंसामूलम् इति भर्तृहरिः लिखति, भट्टोजीदीक्षितः लिखति। अर्थवत्वं कस्य अर्थबोधकत्वं कस्य इति विचारः। इदानीम् अद्य अस्मिन् सत्रे विशिष्टव्याख्यानं कर्तव्यम् इति निर्देशः लब्धः। साक्षादागन्तुं न पारयामि, स्वास्थ्यं तादृशं नास्ति, बहु दूरतः वर्तते प्रदेशः अस्मद्ग्रामात्। अतः अस्मिन् काले तत्र आगत्य पाठनं तु यद्यपि सन्तोषप्रदं भवति तथापि आगन्तुं न पारयामि इति कृत्वा आन्लैन् माध्यमेनैव परोक्षप्रियाः एव देवाः इति परोक्षरूपेणैव इदानीं व्याख्यानं कर्तुम् इच्छामि। अर्थवत्वं नाम अर्थबोधकत्वम्। अर्थवत्वं कस्य अर्थबोधकत्वम् इति विचारः। शब्दाः अस्माभिः श्रूयन्ते, शब्दैश्च अर्थज्ञानं जायते। तत्रापि भाष्ये शब्दैः अपशब्दैश्च अर्थः बोध्यते इत्युक्तं। समानायाम् अर्थावगतौ शब्दैश्च अपशब्दैश्च शास्त्रेण धर्मनियमः यथा लौकिकवैदिकेषु। अन्यत्र विचारः अस्ति। वैयाकरणैः शब्दानां बोधकत्वं स्वीकृतं। शब्दाः अर्थबोधकाः। तत्र अर्थबोधकाः शब्दाः इत्युक्ते अस्माभिः श्रूयमाणाः वर्णविशेषाः वर्णाः बोधकाः भवन्ति वा, वर्णसमुदायः बोधको भवति वा, एतद्वर्णव्यङ्ग्यः स्फोटः बोधको भवति वा इत्यादिः विचारितः अत्र शास्त्रे व्याकरणशास्त्रे। आरम्भे शब्दः नाम कः? शब्दः इत्युक्ते शब्दः कः कीदृशः शब्दः? स्फोटात्मकः इति शब्दः इति वर्तते। अत्र स्फोटविषये इदानीं किञ्चित् परिचयं करोमि। स्फोटस्य स्वरूपं किं, स्फोटस्य आवश्यकता कीदृशी, स्फोटप्रभेदाः के सन्ति, स्फोटविषये केषु केषु ग्रन्थेषु अस्माभिः विचारः द्रष्टुं शक्यते, स्फोटस्य प्रथमतः निरूपणं केन कृतम् इत्यादिकं तत्र शास्त्रे विचारितमस्ति। प्रथमतः भाष्यम् अस्माकं सर्वथा मूर्धन्यं प्रमाणं भवति खलु, यथोत्तरं मुनीनां प्रामाण्यम् इति। भाष्यमेव मूलं भवति। भाष्यम् आधारीकृत्य हरिग्ना वाक्यपदीयं निर्मितं। वाक्यपदीयेपि अयं विचारः अस्ति। तादृशविचारम् आधारीकृत्यैव नागेशभट्टः मञ्जूषां प्रणीतवान्। तत्रापि अयं विचारः अस्ति।
एवं भट्टोजिदीक्षितः एव स्वयं शब्दकौस्तुभरूपेण शब्दकौस्तुभमिति नाम्ना भाष्यस्य व्याख्यानम् अकरोत्। तत्रापि अयं विचारः अस्ति। एवं कौण्डभट्टः इति कश्चन पण्डितः, सः भूषणं निर्मितवान्, भूषणसारमपि निर्मितवान्। तत्र भूषणसारग्रन्थेपि आदिमहाश्लोकः प्रार्थनारूपेण अस्माभिः पठितः। सः श्लोकः कौण्डभट्टेन रचितः। तत्रापि अयं विचारः अस्ति। सामान्यतः स्फोटविषये विचारः कर्तव्यः चेत् स्फोटस्य निरूपणं कुत्र कुत्र लभ्यते इति प्रथमतः ज्ञातव्यं। केषु ग्रन्थेषु? महाभाष्ये तावत् तत्र तत्र स्फोटस्य विचारः दृश्यते। आरम्भे एव स्फोटविषये विचारं पश्यामः। अनन्तरं वाक्यपदीयम् इति ग्रन्थः भर्तृहरिणा रचितः। तत्र काण्डत्रयमस्ति, ब्रह्मकाण्डं, पदकाण्डं, वाक्यकाण्डम् इति च। तत्र ब्रह्मकाण्डं नाम स्फोटप्रतिपादकः ग्रन्थविशेषः। तत्र ब्रह्मकाण्डे आदितः प्रभृति काण्डे सर्वत्रापि स्फोटस्यैव विचारः कृतः। तदनुबन्धविचाराश्च केचन सन्ति। तत्र स्फोटस्य निरूपणं सम्यक् विस्तरेण कृतम्। इदानीं वाक्यपदीयमनुसृत्य वयं विचारयामश्चेत् महान् समयः अपेक्ष्यते, तत्र न गच्छामः। परन्तु तत् सङ्ग्रहभूतं व्याख्यानं कौण्डभट्टरचिते भूषणसारे अन्तिमः परिच्छेदः स्फोटपरिच्छेदः। तत्र धात्वर्थनिर्णयः, आख्यातात् इत्येवं रीत्या बहून् प्रकरणानि समाप्य अन्ते स्फोटनिर्णयः इति कश्चन भागः तैः निर्मितः। तत्र समग्रतया स्फोटस्य विचारः प्रदर्श्यते। एवं लघुमञ्जूषां नागेशभट्टः निर्मितवान्। तत्र नागेशभट्टेन वैयाकरणसिद्धान्तमञ्जूषा इति एका निर्मिता। अनन्तरं तस्यैव सारभूततया वैयाकरणसिद्धान्तलघुमञ्जूषा इत्यपि ग्रन्थः निर्मितः। तत्र आरम्भः स्फोटेनैव कृतः। किञ्च अयमपि विशेषः अस्ति। स्फोटायनः इति कश्चन ऋषिः आसीत् पाणिनेः पूर्वमेव। अवं स्फोटायनस्य इति पाणिनिः तं स्मरति। अवं स्फोटायनस्य। एवं स्फोटायन ऋषेर्मतं परिष्कृत्य उक्तवान् नागेशः इति वैयाकरणसिद्धान्तलघुमञ्जूषायाः स्फोटवादः इत्यपि नामान्तरमस्ति। मञ्जूषा ग्रन्थस्यैव स्फोटवादः इति ग्रन्थनाम। स्फोटवादः इत्युक्ते अस्माकं भ्रमः जायते। स्फोटवादः इति ग्रन्थस्य नाम कथं भवति? ग्रन्थप्रतिपाद्येषु विषयेषु अन्यतमः अयं स्फोटविचारः भवति। परन्तु स्फोटवादः इत्येव ग्रन्थस्य नाम कृतं। वैयाकरणसिद्धान्तलघुमञ्जूषा इति ग्रन्थनाम यद्यपि प्रसिद्धं, तथापि स्फोटायन ऋषेर्मतं परिष्कृत्य उक्तवान् नागेशः, तेन उमया सह प्रीयतां शिवः इति अन्ते लिखति। अतः स्फोटवादः इत्येव मञ्जूषायाः इत्यापि नामान्तरमस्ति। अत्र स्फोटायन ऋषिः प्रथमं स्फोटस्य प्रतिपादकः। तदनन्तरं मुनित्रयमपि पाणिनि, कात्यायन, पतञ्जलयः त्रिमुनिव्याकरणमिति व्याकरणप्रणेतारः मुनयः त्रयः तत्र व्याकरणविषये स्फोटविषये सम्यक् ज्ञानं प्रदच्छन्ति। तदनन्तरं भाष्यस्य व्याख्यानभूते वाक्यपदीयग्रन्थे तत्रापि अयं विचारः विस्तरेण कृतः। यद्यपि व्याकरणशास्त्रं शब्दसाधुत्वप्रतिपादनाय प्रवृत्तं, तथापि तस्य स्वर्गसाधनत्वम् अपवर्गसाधनत्वं च अस्ति इति भर्तृहरिः सम्यक् निरूपितवान्। अत एव व्याकरणं दर्शनं भवति इति सम्यक् निरूपितं वाक्यपदीये। व्याकरणं शास्त्रं भवति, स्मृतिः भवति, आगमः इत्यपि नाम अस्ति। शास्त्रं, दर्शनं, स्मृतिः, आगमः इत्येवम् अनेके शब्दाः व्याकरणविषये प्रयुज्यन्ते। तत्र तत्र सैषा व्याकरणस्मृतिः इति स्मृतित्वेन उल्लिख्यते। भ्रष्टो व्याकरण आगमः इति आगमत्वेन कीर्तितम्। दर्शनं तद् अधीत्य स्वञ्च दर्शनं, न्यायप्रस्थानमार्गान् अभ्यस्य अधीत्य स्वञ्च दर्शनं प्रणीतो गुरुणास्माकमयमागमसङ्ग्रहः इति भर्तृहरिवाक्यपदीये लिखति। अतः आगमत्वेन, दर्शनत्वेन, स्मृतित्वेन, शास्त्रत्वेन
अंगेषु प्रधानम् अंगं भवति, षडङ्गेषु प्रधानम् अंगं भवति व्याकरणम्। एवञ्च वेदाङ्गत्वेन च व्याकरणं सर्वप्रसिद्धं भवति। तत्र अर्थवत्वं कस्य इति विचारे क्रियमाणे वस्तुतः अर्थवत्वं स्फोटस्यैव इति। भवद्भिः अर्थवत्सूत्रं प्रौढमनोरमा पठिता खलु, तत्रापि परमार्थतस्तु स्फोट एव अर्थवान् इति लिखितमस्ति भट्टोजीदीक्षितेन। परमार्थतस्तु स्फोट एव अर्थवान्, स्फोटस्यैव अर्थवत्वं, स्फोटयः एव अर्थप्रतिपादकः इति लिखितमस्ति। अस्मिन् सत्रे स्फोटो नाम कः, स्फोटस्य आवश्यकत्वं कथम् उपपादनीयं भवति, स्फोटः कतिविधः, स्फोटेषु मुख्यः कः इत्यादयः केचन विषयाः यथामति यथा समयं च विव्रियन्ते। तत्र लघुमञ्जूषायाः आरम्भः भवति, नागेशकृतलघुमञ्जूषायाः। तत्र वाक्यस्फोटः अतीव मुख्यः इति प्रारम्भं करोति नागेशः ग्रन्थः। तत्र वाक्यस्फोटो मुख्यः, लोके तस्यैव अर्थबोधकत्वात् तेनैव अर्थसमाप्तेश्च इति हेतुद्वयं प्रदर्शयति। अस्माभिः लोके अनुभवः कथं वर्तते, अस्माभिः अनुभूयमानः पदार्थः, एकं वाक्यं स्मृतं चेत् वाक्यस्य अर्थं वक्तुं प्रभवामः। केवलम् एकपदश्रवणे निराकाङ्क्षः अर्थः न बोध्यते, साकाङ्क्षः असमाप्तः असमग्रः अर्थः एव ज्ञायते। परन्तु वाक्यश्रवणे तु इदं वाक्यम् अस्मिन् अर्थे बोधकम्, अस्मिन् अर्थे शक्तम् इति वर्तते। तत्रापि केचन वाक्यं वाक्यार्थबोधकम् इति वदन्ति, वाक्यस्थानि पदानि अर्थानि बोधयन्ति इति केचन वदन्ति। पदे च प्रकृतिप्रत्ययौ भवतः तत्र प्रकृतिः अर्थबोधिका, प्रत्ययः अर्थबोधकः इत्यपि वदन्ति। एतत् सर्वम् अनुभवारूढम् अस्माकं। रामः इति पदं वर्तते, रामशब्दः, तदनन्तरं प्रथमा विभक्तिः, रामशब्दस्य अर्थः कः, प्रथमा विभक्तेः अर्थः कः इत्यादिकमपि वयं शृणुमः। एवं रामम् इति रामशब्दात् द्वितीया विभक्तिः, तर्हि द्वितीयायाः कर्म अर्थः, रामशब्दस्य रामः अर्थः, तयोः सम्बन्धे रामनिष्ठं कर्मत्वं, रामाभिन्नं कर्म, रामकर्मकम् इत्यादिरीत्या शाब्दबोधः वर्ण्यते। तत्रापि अनेके मतभेदाः सन्ति। कर्मत्वं द्वितीयार्थः इति नैयायिकाः वदन्ति, कर्म द्वितीयार्थः इति वैयाकरणाः वदन्ति, करणत्वम् अधिकरणत्वम् इत्येवं रीत्या अर्थं वर्णयन्ति इतरे नैयायिकादयः। तत्र कर्म करणम् इत्यादिकम् अर्थः इति वैयाकरणैः उच्यते। एवं स्थिते तत्र वाक्यस्फोटो अतीव मुख्यः, लोके तस्यैव अर्थबोधकत्वात् तेनैव अर्थसमाप्तेश्च इति वक्ति नागेशः। वाक्यस्फोटः मुख्यः इत्युक्ते वाक्यस्फोटः नाम वाक्यं बोधकं, वाक्यम् अर्थबोधजनकं, वाक्यम् अर्थवत् इत्येवर्थः। वाक्यमेव अर्थवत् भवति, वाक्यस्यैव अर्थबोधकत्वं लोके दृश्यते। वाक्ये श्रुते वा विज्ञाते वा अर्थः इतरां निराकाङ्क्षः सन् बुध्यते अस्माभिः। अत एव तत्र न्यायभाष्यकार सम्मतिमपि प्रदर्शयति नागेशः। पदसमूहो वाक्यम् अर्थसमाप्तौ इति ग्रन्थः न्यायभाष्ये वर्तते। तत्र समर्थमिति शेषः इति शेषपूरणं कृत्वा तस्य अर्थं वर्णयति नागेशभट्टः। पदसमूहः वाक्यम् अर्थसमाप्तौ समर्थम्। इदानीम् अत्र कश्चन विचारः कर्तव्यः। प्रथमतः आरम्भश्लोकस्यापि विशेषं स्मृत्वा अनन्तरं गच्छामः। श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगद् एतद् विवर्तते इति मङ्गलश्लोकः, भूषणसारस्य मङ्गलश्लोकः वर्तते। भूषणसारग्रन्थस्य विचारः कीदृशः वर्तते चेत् तत्र कारिकाः सन्ति, कारिकानां विवरणमपि वर्तते। कारिकाः भट्टोजीदीक्षितप्रणीताः, तद्विवरणं तु कौण्डभट्टेन कृतं। कौण्डभट्टकृतस्य विवरणस्य भूषणमिति भूषणसारः इति च नाम। दीक्षितविरचिताः कारिकाः वैयाकरणमतोन्मज्जनम् इति नाम्ना प्रसिद्धाः। भट्टोजीदीक्षितः एव कौमुदीकारः,
प्रौढमनोरमा रचयिता एवं शब्दकौस्तुभकर्ता तत्रापि प्रौढमनोरमायाः कर्ता भट्टोजीदीक्षितः एव मनोरमाकरणानन्तरं पूर्वं तत्र शब्दकौस्तुभं प्रणीतवान्। तेनैव उक्तं फणिभाषितभाष्याब्धेः शब्दकौस्तुभः उद्धृतः तत्र निर्णीत एव अर्थः संक्षेपेण इह कथ्यते। फणिभाषितभाष्याब्धेः फणि नाम पतञ्जलिः, पतञ्जलिना प्रणीतं यद् भाष्यं वर्तते तादृशं भाष्यम् अब्धितुल्यं सागरसदृशं समुद्रतुल्यं। तत्र कौस्तुभमिति नाम्ना एकः मणिः अस्ति। यथा महाविष्णुः कौस्तुभमणिं धत्ते, कौस्तुभमणिः समुद्रात् उद्धृतः। एवञ्च तद्वत् कौस्तुभमणिवत् शब्दकौस्तुभग्रन्थः महाभाष्यरूपात् समुद्रात् उद्धृतः। फणिभाषितभाष्याब्धेः शब्दकौस्तुभः उद्धृतः तत्र निर्णीत एव अर्थः संक्षेपेण इह कथ्यते। शब्दकौस्तुभे अयं विषयः सर्वोऽपि कथितः निर्णीतः, तत्र निर्णीत एव अर्थः संक्षेपेण इह कथ्यते इति कथयति भट्टोजीदीक्षितः। तादृशग्रन्थस्य वैयाकरणमतोन्मज्जनाख्य कारिकाभागस्य यद्विवरणं कौण्डभट्टेन कृतं भूषणमिति नाम्ना, भूषणसार इति नाम्ना च तादृशग्रन्थस्य आदिमश्लोकः अयं। तत्र श्रीलक्ष्मीरमणं नौमि। श्रीलक्ष्मीरमणः अर्थात् ज्ञायते खलु, महालक्ष्मीपतिः, लक्ष्मीपतिः श्रीमन्नारायणः महाविष्णुः। गौरीरमणरूपिणं, गौरीरमणः इत्युक्ते पार्वतीपतिः परमशिवः। तत्र शिवकेशवयोः अभेदः सूच्यते अत्र। परन्तु व्याकरणशास्त्रेपि इयं मर्यादा अस्ति। व्याकरणञ्च शिवप्रसादात् लब्धम् इति वयं जानीमः खलु। नृत्तावसाने नटराजराजो ननादढक्कां नव पञ्चवारम् उद्धर्तु कामः सनकादिसिद्धान् एतद्व्यमर्शे शिवसूत्रजालम् इति प्रसिद्धः श्लोकः नन्दिकेश्वरकृतकाशिकायाम् अस्ति। तादृशश्लोकात् माहेश्वरसूत्राणि आधारीकृत्य व्याकरणं पाणिनिना प्रणीतम्। व्याकरणसूत्राणां माहेश्वरसूत्राणां उपदेशकः महेश्वरः भवति भङ्ग्यन्तरेण धक्कानादरूपेण माहेश्वरसूत्राणि पाणिनिः लब्धवान्। धक्कानादं श्रुत्वा माहेश्वरसूत्राणि लब्धवान्। नागेशभट्टः अपि तत्र वदति एतदानुपूर्वीका श्रुतिरेव एषा, एतदानुपूर्वीका श्रुतिरेव एषा इति वदति। ऐवन् अरुळिक् इत्यादि 14 सूत्राणि वर्तन्ते खलु, तादृश आनुपूर्वीका श्रुतिः एषा। अत्र सर्वत्र सूत्रेषु अन्त्यं वर्णचतुर्दशं धात्वर्थं समुपादिष्टं पाणिन्यादि इष्टसिद्धये। पाणिन्यादीनाम् इष्टसिद्ध्यर्थं तादृशश्रुतिं भङ्क्त्वा एकैकस्य भागस्य एकैकम् अनुबन्धं योजयित्वा 14 सूत्राणि प्रणीतानि। अत्र सर्वत्र सूत्रेषु अन्त्यं वर्णचतुर्दशं धात्वर्थं समुपादिष्टं। धात्वर्थम् इत्यस्य विवरणं प्रदर्शयति नागेशभट्टस्य ग्रन्थेषु दृश्यते। धात्वर्थं धातुमूलक शब्दशास्त्रप्रवृत्त्यर्थं, धातुमूलकशब्दशास्त्रप्रवृत्त्यर्थम् अनुबन्धान आसञ्जनं कृतम्। एवञ्च अनुबन्धेन प्रत्याहारज्ञानं जायते, तदनन्तरं सूत्राणाम् अर्थबोधः सिद्ध्यति, व्याकरणशास्त्रज्ञानं भवति इति एवं प्रक्रिया तत्र प्रदर्श्यते। अपरः विशेषः अस्ति, अष्टाध्यायी तु महेश्वरसूत्राणि आधारीकृत्य प्रवृत्तः। अन्ते तु आ इति आदरातिशयपूर्वकम् आ इति सूत्रेण समाप्तिः कृता। तत्र अकारः विष्णुवाचकः। एवञ्च शिवकेशवयोरभेदः पाणिनेरभिमतः। तत्र शिवविषये केशवविषये च अभिप्रायभेदः नास्ति, उभयोरपि समानप्राधान्यम् अस्ति इति सूच्यते। तादृशार्थं मनसि निधाय एव अत्र प्रार्थनाश्लोकेपि श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणम् इति उक्तवान् दीक्षितः। तत्र अनन्तरं प्रकृतः विषयः स्फोटरूपम् इति एकं विशेषणं दत्तं तेन। सः महाविष्णुः भवतु, सः शिव अभिन्नः भवतु,
तस्य रूपं किं? स्फोटरूपं। स्फोटरूपं ब्रह्म इति। सः महाविष्णुः इति पदेन उच्यताम् अथवा शिवः इति पदेनापि उच्यतां। सः वस्तुतः स्फोटरूपः, स्फोटरूपं परं ब्रह्म इति एव तत्र स्फोटरूपम् इति विशेषणदानेन अस्माभिः ज्ञायते। तस्मात् ब्रह्मणः स्फोटरूपात् ब्रह्मणः सकाशात् एतस्य जगतः विवर्तः, एतस्य जगतस्य प्रकाशः जायते। तत्र जगदेतद् विवर्तते। विवर्तते इत्यस्य अर्थः कः इत्युक्ते अतात्विकः अन्यथाभावः विवर्तः। वस्तुतः परिणामो नास्ति, परन्तु तस्मात् तं दृष्ट्वा जगदिति भ्रान्तिः जायते, जगत् इति ज्ञानं जायते। अतः ब्रह्मणः विवर्तः अयं प्रपञ्चः। इदं वेदान्तसिद्धान्ते यथा ब्रह्मणः सकाशात् प्रपञ्चस्य अभिव्यक्तिः, अतः ब्रह्मैव प्रपञ्चरूपेण भासते, ब्रह्म विवर्तः प्रपञ्चः इति अद्वैत वेदान्तिनः वदन्ति। तद्वत् वैयाकरणाः स्फोटविवर्तः सर्वोऽपि प्रपञ्चः, स्फोटाक्षस्य ब्रह्मणः विवर्त एव सर्वोऽपि प्रपञ्चः इति वदन्ति। अतः सर्वजगदुपादानकारणं स्फोटाख्यं ब्रह्म इति लभ्यते। सर्वजगदुपादानकारणं स्फोटरूपं ब्रह्म। अतः तस्य ब्रह्मणः नमस्कारः कृतः, स्फोटरूपं यतः सर्वं जगदेतद् विवर्तते इति प्रार्थनाश्लोके उक्तवान् सः। तत्र स्फोटस्यैव सर्वजगदुपादानत्वं कथम् इति प्रश्नः भवति। वागेव विश्वाभुवनानि जज्ञे इति श्रुतिः। वागेव सर्वभुवनानाम् उत्पत्तिकारणं भवति। स भूरिति व्याहरत् भुवमसृजत इत्यपि तत्र तत्र ग्रन्थेषु उल्लेखः दृश्यते मञ्जूषायासु। भूः इति शब्द उच्चारणमात्रेण भूमेः सृष्टिर्जाता। एवञ्च शब्देभ्यः एव सृष्टिः जायते। ओङ्कार एव सर्वा वाक् सैषा स्पर्शोष्पभिर्व्यज्यमाना बह्वी नानारूपा भवति इति अन्यत्र उक्तम् अस्ति। एवं पश्यामश्चेत् किं लभ्यते? सर्वस्यापि जगतः मूलकारणं भवति शब्दः। स च शब्दः कीदृशः इति विवेचनीयमस्ति। शब्दः कीदृशः इति विवेचने कृते अस्माभिः लोके अनुभवसिद्धं शब्दस्य चातुर्विध्यं बुद्धौ आरोहति। परा, पश्यन्ति, मध्यमा, वैखरी इति वाक् चातुर्विध्यं प्रदर्श्यते। तत्र परावाक्, पश्यन्ति वाक्, मध्यमा, वैखरी तादृश चतुर्विध स्थानेषु अयं स्फोटः कुत्र अन्तर्भवति इति विचारणं कर्तव्यं भवति। इदानीं स्फोटस्य कोशौ स्फोटो नाम। तत्र स्फोटविषये लघुमञ्जूषायां कश्चन विचारः नागेशभट्टेन प्रदर्शितः। सृष्टिविषये तैः उक्तं सृष्टिः बहुधा सृष्यते। औपनिषदसृष्टिप्रक्रिया अन्यादृशी, तान्त्रिकसृष्टिप्रक्रिया अन्यादृशी, लोके व्यवहारसिद्धा सृष्टिप्रक्रिया अन्यादृशी। परन्तु मञ्जूषायां नागेशभट्टेन एका तान्त्रिकसम्मता सृष्टिप्रक्रिया आदृता। तादृशप्रक्रियानुसारं स्फोटस्य स्वरूपं वर्णयति नागेशभट्टः। तदपि ग्रन्थं पठित्वा एव भवद्भ्यः श्रावयामि। इदानीं प्रलये नियतकाले परिपाकं गतानां सर्वप्राणिकर्मणाम् उपभोगानन्तरं प्रलयात् लेन सर्वजगत्का माया चेतने ईश्वरे लीयते इति लिखति ग्रन्थकारः। तदेव वयं सर्वे प्राणिनः प्रारब्धम् अनुभवामः। सर्वे प्राणिकर्मणाम् उपभोगेन क्षयः भवति। तदनन्तरं प्रलयः जायते, सर्वं जगत् लीनं भवति। कुत्र लीनं भवति? मायायां लीनं भवति। माया च चेतने ईश्वरे लीयते। तथा च पूर्व प्राणिनः ये सन्ति तेषां कर्म परिपाको जातस्य तेषां लयः भवति। ये अपरिपक्वकर्मणः अपरिपक्वप्राणिकर्मणां कालवशात् परिपाकः तदा तत्फलप्रदानाय पुनः सृष्टिः आरभ्यते, भगवतः सृष्टिः आरभ्यते। एवञ्च सर्वे प्राणिनः सन्ति, प्राणिभिः कर्माणि आचरितानि, तेषां कर्मणाम् उपभोगेन क्षयः केषाञ्चित् विषये भवति। ये तु अपरिपक्वकर्मणः तेषां कर्मणां फलं नानुभूतं, तेषां कर्मफलम् अनुभोक्तव्यं भवति इति
तेषां फलप्रदानाय भगवतः सृष्टिः भवति। तत्र नागेशः वदति स च सृष्टिः अबुद्धिपूर्विकैव। अबुद्धिपूर्विका इत्यस्य अर्थः कः? अबुद्धिः नाम अविद्या। अबुद्धिः बुद्ध्यभावः इति न वक्तव्यम्। अबुद्धिः इत्यस्य अविद्या इत्यर्थः। अविद्या इत्यस्य अर्थः कः इत्युक्ते माया, अज्ञानं, माया। तत्र अभावबोधकः न भवति। अविद्या अबुद्धिपूर्विका सृष्टिः इति मायापूर्विका सृष्टिः इत्यर्थः। एवञ्च ईश्वरस्य मायावशात् सृष्टिः भवति। तत्र मायापुरुषौ आविर्भवतः इत्युक्तम्। तदनन्तरम् ईश्वरस्य शुश्रूषात्मिका मायावृत्तिर्जायते इति लिखति नागेशः। तदनन्तरं सत्त्वरजस्तमोगुणात्मकं बिन्दुरूपम् अव्यक्तम् उत्पद्यते। मायाविवृत्ति अनन्तरं मायावृत्तिः जाता। तदनन्तरं बिन्दुरूपम् उत्पद्यते। अस्मात् बिन्दोः वर्णादिविशेषरहितं शब्दब्रह्म अपरनामधेयं सृष्टिपयोगि अवस्थाविशेषरूपं चेतनमिश्रं नादमात्रं जायते इति लिखति। किं कारणम्? अस्मात् बिन्दोस्तस्मात् विद्यमानात् रवः अव्यक्तापरो भवतु स एव श्रुतिसम्पन्नैः शब्दब्रह्मेति गीयते इति नन्दूषायां ग्रन्थसन्दर्भः अस्ति। सा च परावाक्, तदेव परावागित्युच्यते। परावाक् नाम बिन्दोः मध्यमायां यो नादांशः स्फोटः, तत् ज्ञानप्रधानं भवति। तस्य च शब्दब्रह्म इति अपरं नामधेयमप्यस्ति। सृष्टिपयोगी अवस्थाविशेषं तद्भवति। तत्र नादैः अभिव्यज्यते तत् अयमर्थः षष्ठी भविष्यति अग्रे। शब्दब्रह्म स्वप्रतिष्ठितया निष्पन्नं भवति, तदेव परावागित्युच्यते। एवम् अस्माभिः पाणिनीयशिक्षायाम् एकः श्लोकः दृश्यते। आत्मा बुद्ध्या समेत्य अर्धान् मनोयुङ्क्ते विवक्षया मनः कायाग्निमाहन्ति स प्रेरयति मारुतं सो अदीर्णः मूर्ध्याभिगतः वक्त्रमापद्य मारुतः वर्णान् जलयते इति वर्णोत्पत्तिप्रकारः वर्णितः शिक्षायां। प्रथमं तावत् वायुः वदति, जठराग्नि प्रेरितः वायुः ऊर्ध्वं गच्छति। मनः कायाग्निमाहन्ति, मनसा कायाग्निः जठराग्निः प्रेर्यते। सः उदीर्णः वक्त्रमापद्य मारुतः वर्णान् जनयते इत्येवं रीत्या जठराग्निप्रदीप्तः वायुः वक्त्रमापद्य वक्त्रप्रदेशं गत्वा तत्र ताल्वादि स्थानेषु आहतः सन् वर्णरूपं भजते। तत्र वर्णोत्पत्तिप्रकारः ईदृशः वर्तते इति शिक्षायां लिखितमस्ति। तत्र प्रथमतः मूलाधारे वर्तमाना वाक् परा इत्युच्यते। सः एव वायुः नाभिपर्यन्तम् आगच्छति चेत् तत् पुंसः इच्छया प्रयत्नः कश्चित् जायते। तादृश यत्र पूर्वकं पवनेन अभिव्यक्तं सत् मनोविषयो भवति, तस्य पश्यन्ति इति नाम। एतद्वयम् अस्माकम् अप्रत्यक्षं। परावाक् वा पश्यन्ति वाग् वा न प्रत्यक्षसिद्धं न भवति। एवञ्च मूलं प्रथमतः परावाक् मूलचक्रस्था, मूलाधारचक्रे वर्तते परावाक्। सदैव परावाक् नाभिपर्यन्तम् आगच्छता वायुना प्रेरितः सन् पश्यन्ति रूपं भजते। तदनन्तरं हृदयपर्यन्तम् आगच्छता तादृशपवनेन तदेव मध्यमा वाक् इति व्यवह्रियते। एवञ्च परा, अनन्तरं पश्यन्ति, अत्यन्तं मध्यमा। इदानीं कण्ठपर्यन्तम् आगता स्वयं स्कर्णपुटपिधाने तत्र संस्कृतपवनेन कण्ठदेशं गत्वा मूर्धानम् आहत्य पुनः परावृत्य मुखदेशं प्राप्य तत्तत्स्थानेषु वाग्रूप अक्षररूपेण अभिव्यक्तो भवति। तादृश वाक् वैखरी वाक् इत्युच्यते। तादृशवाक् एवञ्च वैखरी वाक् परस्रोत्रेणापि ग्रहणयोग्या भवति। मध्यमा वाक् तु परावाक् पश्यन्ति वाक्य ग्रहणयोग्या न भवति। मध्यमा वाक् तु स्वयं कर्णपिधाने श्रोतुं शक्यते, परश्रवणयोग्या न भवति इति वाक्चातुर्विध्यं तत्र प्रदर्शितं भवति। आहत्य परावाक्, पश्यन्ति वाक्, मध्यमा वाक् एवं वैखरी वाक्।
वैखरीवागेव अस्माभिः सर्वैरपि श्रूयते। वैखरीवाक् सैव वैखरी इत्यभिधीयते। एवञ्च परावाक् तावत् श्रवणयोग्या न भवति, तत् वर्णादिविशेषरहितः अपि रहितापि भवति। अत एव त्रय्यावाचः परं पदम् इति भर्तृहरिः लिखति। एवञ्च व्याकरणं त्रय्यावाचः परं पदं वैखर्या मध्यमायाश्च पश्यन्त्याश्च एतदद्भुतम् इति लिखति। एतदनन्तरं मास्तु, इदानीं प्रकृतः विषयः परा पश्यन्ति मध्यमा वैखरी इति चतुर्विध भेदभिन्नायां वाचि अयं स्फोटः कुत्र अन्तर्भवति? परावाक् वा मध्यमायां वा पश्यन्त्यां वा वैखर्यां वा इति विचारः कृतः। तत्र मध्यमायां यो नादांशः स एव स्फोटरूपः इति नागेशः स्वस्य मञ्जूषायां सिद्धान्तं प्रदर्शयति। तत्र मध्यमायां यो नागांशः स एव स्फोटः। एवञ्च तत्तत् वर्णपदादिरूपेण ताल्वोष्ठपुटादि अभिघातात् ज्ञानविषयः वाचः मध्यमायाः नादांश एव स्फोटः इति निष्कर्षः इति नागेशभट्टस्य निर्णयः। परावाक् पश्यन्ति वाक् तु ग्रहणयोग्या न भवति, स्फोटस्य ग्रहणं तु भवत्येव खलु। अतः मध्यमायां यः नादांशः सः स्फोटः इति वदति। सः स्फोटः कथं युज्यते इत्युक्ते वैखरीनादः तत्र स्फोटस्य अभिव्यञ्जकः। अयमर्थः कुत्र लब्धः इति चेत् एकवारं भाष्यं पश्यन्तु। भाष्ये आरम्भे पस्पशान्निके एव अथ गौरित्यत्र कः शब्दः इति प्रश्नः कृतः। अथ गौरित्यत्र कः शब्दः? गौः इत्युच्यते अस्माभिः। गौरिति उच्यते अस्ति। केचन अर्थाः बुद्धौ भासन्ते। ते के? जातिः, व्यक्तिः, क्रिया, सामान्यं, द्रव्यम् इत्यादयः अर्थाः भासन्ते। तत्र शब्दः इति कः अर्थः बोध्यते इति अभिप्रायेण सः प्रश्नः कृतः। अथ गौरित्यत्र कः शब्दः इति भाष्यं। तत्र कैयटः लिखति, गौरिति विज्ञाने प्रतिभासमानेषु वस्तुषु कः शब्दशब्दाभिधेयः इति प्रश्नस्य आशयं विवृणोति। प्रश्नः भाष्ये दृश्यते, गौरित्यत्र कः शब्दः इति। प्रश्नस्य अर्थः कः? गौरित्यत्र कः शब्दः? गोशब्दः एव इति वदामः, परन्तु न। गौः इत्युक्ते अनेके अर्थाः बुध्यन्ते। तत्र सास्नालाङ्गूलादिवत् पिण्डं बोध्यते, द्रव्यम्। एवम् इङ्गितचेष्टितनिमिषतादिकं दृश्यते, स क्रिया भवति। तत्र भाष्ये एव द्रव्यं नाम तत्, गुणो नाम सः, क्रिया नाम सा, सामान्यं हि तत् इत्येतरीत्या तत्तत् व्यावृत्तिपूर्वकं शब्दः कः इति प्रश्नः स्थापितः। द्रव्यं न भवति, गुणोऽपि न भवति, कर्मापि न भवति, सामान्यमपि न भवति, कः शब्दः इति प्रश्नः अवशिष्टः। तत्र प्रश्नस्य समाधानपरतया भाष्येषु वाक्यद्वयं श्रूयते। येनोच्चारितेन शास्नालाङ्गूलककुटखुरविषाणिनां सम्प्रत्ययो भवति स शब्दः। भवन्तः सर्वेपि व्याकरणं पठित्वा आगच्छन्ति वा? सत्रे व्याकरणं अधीतवन्तः के? एवं हस्तं ऊर्ध्वं प्रदर्शयन्तु। ये व्याकरणम् अधीत्य अत्र आगताः, पूर्वं व्याकरणशास्त्रग्रन्थान् भाष्यादिकं वा कौमुदीं शेखरम् इत्यादि ग्रन्थान् पठित्वा ये आगताः ते स्वहस्तं धृत्य प्रदर्शयन्तु। केचन व्याकरणम् अधीत्य आगताः, केचन व्याकरणविषये जिज्ञासया आगताः। तत्र भाष्ये एवमस्ति, कौमुद्याम् एवमस्ति चेत् सर्वेषां श्रमः भवति खलु। अतः इदं पृष्टं मया। भाष्यं यैः पठितं ते तु अवश्यं ज्ञातुं प्रभवन्ति, परन्तु यैः भाष्यं न पठितं तत्र तस्य विवरणम् अपेक्षते। येन पङ्क्तिः शनैश्शनैः पठामि वाक्यं। येन उच्चारितेन सास्नालाङ्गूल ककुदखुरविषाणिनां सम्प्रत्ययो भवति सः शब्दः। येन उच्चारितेन इत्यस्य अर्थः कः? येन प्रकाशितेन, येन उच्चारितेन, येन प्रकाशितेन।
तस्य अर्थः कः स्फोटेन येनोच्चारितेन स्फोटेन का सास्ना लाङ्गूल ककुद खुर विषाणिनाम् इत्युक्ते गोः अवयवाः एते सर्वे तादृश अवयवविशिष्टस्य विशिष्टायाः गोव्यक्तेः बोधः भवति सास्ना सास्नादिमत्वं गौर्लक्षणं ककुदं नाम मूत्रं भाद्रभाषायां मूत्रमित्युच्यते एवं तालु ककुद खुर पादस्य पादे विद्यमानः कश्चन भागः विषाणं नाम शृङ्गम् एवं सास्ना लाङ्गूल ककुद खुर विषाणिनां सम्प्रत्ययः भवति ज्ञानं भवति सः शब्दः स एव एतेषां ज्ञापकः एतादृशसमुदायस्य बोधकः यः वर्तते सः शब्दः इत्युक्ते तादृशबोधकः शब्दः इत्युक्ते गौः इत्यत्र गोशब्दे गकारः वर्तते औकारः वर्तते विसर्गश्च वर्तते गौः इत्युक्ते गकार औकार विसर्जनीयाः एतेषु गकारः एकः वर्णः औकारः एकः वर्णः विसर्जनीयोऽपि कश्चन वर्णः एते वर्णाः गोरूपमर्थं बोधयन्ति वा एतत् वर्णसमूहं व्यङ्ग्यः कश्चन पदार्थः स्फोटाख्यः शब्दः इत्युच्यते वा इति विचारः केवलं गकारश्रवणे गोरूपार्थः बुध्यते वा केवल गकारः गोः वाचकः इति वक्तुं शक्यते वा यदि गकारः एव गां ब्रूयात् तर्हि इतरे वर्णाः अनर्थकाः भवन्ति खलु प्रथमवर्ण एव रामः इत्युक्ते रेफः अस्ति रेफ एव रामस्य बोधकः इति चेत् तदनन्तरम् आकारः मकारः अकारः विसर्गः इत्यादिकं व्यर्थमेव भवति खलु एवञ्च पदे प्रथमवर्णस्यैव अर्थबोधकत्वं स्वीक्रियते चेत् इतरे वर्णाः व्यर्थाः भवेयुः न तथा न भवति गकार औकार विसर्जनीयाः इत्युक्ते यावत् गकारे वाग्वर्तते न तावत् औकारे अत्र वर्णोत्पत्तौ कश्चन प्रयत्नः अपेक्षते किञ्चित् स्थानमपि अस्ति उपसंहृत्य तं यत्नम् अन्यञ्च यत्नमुपादाय अन्यो वर्णः प्रवर्तते इति भाष्ये अस्ति एवञ्च एकः गकारः उच्चारणीयः इति चेत् गकारः कण्ठस्थानिकः खलु अकुह विसर्जनीयानां कण्ठः इति कवर्गः वर्तते कवर्गस्य स्थानं भवति कण्ठः कवर्गः स्पृष्टं प्रयत्नं स्पर्शानाम् इति स्पर्शः भवति किल पादयोः अवसानाः स्पर्शाः इति अतः स्पृष्टप्रयत्नम् एवञ्च कण्ठं स्थानम् एवं स्पृष्टं प्रयत्नं च स्वीकृत्य गकारः उत्पद्यते तदनन्तरम् औकारः वर्तते गकारानन्तरम् औकारः औकारस्य स्थानं किं भवति ओदौतोः कण्ठोष्ठम् इति कौमुद्यां लिखितं कण्ठोष्ठस्थानिकः एवम् औकारः स्वरः इति कृत्वा विवृतं स्वराणाम् इति विवृतप्रयत्नः स्थानं भिद्यते प्रयत्नः भिन्नः यावत् गकारे वाग् वर्तते न तावद् औकारे अतः एकं वर्णम् उच्चार्य तं स्थानं तं प्रयत्नं च विहाय अन्यत् स्थानम् अन्यं प्रयत्नं च स्वीकृत्य अन्यो वर्णः उच्चार्यते इत्येवं वक्तव्यं भवति एवञ्च गकारः उच्चारितस्य तदानीम् औकारः नास्ति यदानीम् औकारः उच्चार्यते तदानीं गकारो नास्ति एवञ्च गकार औकार विसर्जनीयाः एतेषां समुदायः प्रसिद्धः न भवति इति इदं च स्फोटस्य आवश्यकतायां बीजं भवति गोशब्देन गोरूपार्थः बोधनीयः रामशब्देन रामः बोध्यः भवति कथं वर्णाः वाचकाः वा वर्णसमुदायः वाचकः भवति वा इति विचारः न केवलं वर्णानां वाचकत्वं कुतः द्वितीयादिवर्णोच्चारण वैयध्यापत्तेः वर्णसमुदायः वाचकः इति चेत् वर्णसमुदायः न भवति तत्र युक्तिः प्रदर्श्यते उच्चरितप्रध्वंसिनां वर्णानां यौगपद्यं प्रौर्वापर्यञ्च असम्भवी एकः वर्णः उच्चार्यते चेत् सः वर्णः चिरस्थायी न भवति एकक्षणं स्थित्वा द्वितीयक्षणे ध्वंसः जायते उच्चारणाधिकरण कालोत्तर कालवृत्तिध्वंसप्रतियोगित्वम् उच्चरितप्रध्वंसित्वम् इति परिष्कारः दृश्यते ग्रन्थः न्यायेपि तादृशं परिचयं लभन्ते वा न वा इति सन्देहः अतः शास्त्रेषु
अनेके विचाराः सन्ति, तत्र प्रौढाः विचाराः भविष्यन्ति। तेषां ज्ञानार्थं सुबोधतया सरलतया तेषां परिचयः सम्पादनीयः। अस्मिन् सत्रे भवतां यद् ज्ञानं भवति तादृशं ज्ञानं व्याकरणशास्त्र अध्ययनाय प्रोत्साहं जनयति। सर्वथा सर्वे ग्रन्थाः इदानीम् अस्माभिः पठिताः इति वक्तुं न शक्यते खलु। प्रौढमनोरमाशब्दरत्नयोः कश्चन भागः अजन्त पुल्लिङ्ग स्त्रीलिङ्ग नपुंसकलिङ्ग प्रकरणानि पठ्यन्ते। तावता समग्रः ग्रन्थः अधीतः इति न वक्तुं शक्यते। अतः परन्तु एतादृशं ज्ञानं शास्त्राध्ययनाय उपयुनक्ति, तत्र उपयोगः लभ्यते। एवं शास्त्रं पठनीयम्, एवं ग्रन्थाः अध्येतव्याः, अस्य ग्रन्थस्य अध्ययने एतावान् प्रयासः करणीयः, तत्र परिचयार्थं शास्त्रपारिभाषिकपदानि ज्ञातव्यानि, शास्त्रीयसम्प्रदायः ज्ञातव्यः भवति इत्येवं रीत्या विचारोपयोगी अन्ये अपि विषयाः तत्र तत्र बोध्यन्ते। एवञ्च इदानीम् अर्थवत्सूत्रं यदा पठितं भवद्भिः तत्र एकां पङ्क्तिं स्मरामः खलु, परमार्थतस्तु स्फोट एव अर्थवान्। तत्र परमार्थतस्तु स्फोट एव अर्थवान् इत्युक्ते प्रकृतिप्रत्ययो बोधको भवतः वा न वा, पदं बोधकं भवति वा न वा, वाक्यं बोधकं भवति वा न वा इत्येवं रीत्या विचाराः प्रवर्तन्ते। तादृशी विचारेषु स्फोटविचारः सम्यक् वाक्यस्फोटस्यैव मुख्यत्वं प्रदर्शयति। तत्र वाक्यस्फोटो अतिनिष्कर्षे तिष्ठति इति मतस्थितिः इति भूषणसारे स्फोटनिरूपणे प्रथमं वर्णयति भट्टोजिदीक्षितः। नागेशः अपि प्रथमतः वाक्यस्फोटो मुख्यः, लोके तस्यैवार्थबोधकत्वात् तेनैव अर्थसमाप्तेश्च इति वदति। एवं भूषणसारग्रन्थेऽपि स्फोटविषये प्रथमतः वाक्यस्फोटो अतिनिष्कर्षे तिष्ठति इति मतस्थितिः इति वदति। एवञ्च वैयाकरणानां सिद्धान्ते वाक्यस्फोटः अत्यन्तं मुख्यः। तदर्थम् अन्येऽपि स्फोटाः वर्णिताः भवन्ति इति लभ्यते। अन्येऽपि स्फोटाः वर्णिताः भवन्ति इत्युक्ते इदानीं प्रश्नः जायते, स्फोटः किमर्थम् आवश्यकः, स्फोटस्य आवश्यकता कीदृशी चेत् केवलं शब्दे ये वर्णाः विद्यन्ते तेषां वर्णानां वाचकत्वं न सम्भवति। यदि प्रथमवर्णः वाचकः भवति द्वितीयादिवर्णोच्चारणं व्यर्थं भवति। अतः प्रथमतः वर्णस्य बोधकत्वं नाङ्गीक्रियते। एवं घटः इति चेत् प्रथमवर्णेनैव अर्थबोधः सिद्धः चेत् द्वितीयादिवर्णाः व्यर्थाः भवन्ति। न तथा न भवति। प्रथमवर्णमात्रश्रवणेन अर्थप्रतीतिः न भवति। पूर्वं ये वर्णाः भवन्ति तादृशवर्णैः कश्चन अनुभवः जायते। तादृश अनुभवजन्यसंस्कारसहकृतः अन्त्यवर्णः अभिव्यक्तः सन् अर्थबोधं जनयति इति वक्तव्यम्। तत्र किं कारणम्? एवञ्च घकारे रामः घटशब्दः स्वीकृतः, घटः इत्युक्ते घकारः, तेन कश्चन अनुभवः जातः, तस्मात् संस्कारः उत्पन्नः। एवम् अकारः, तस्मादपि संस्कारः कश्चन जातः। एवं टकारस्यापि अनुभवः संस्कारः। एवं क्रमेण प्रथमवर्णजन्य संस्कारसहित, द्वितीयवर्णजन्य संस्कारसहित, तृतीयवर्णजन्य संस्कारसहित चरमवर्णेन अभिव्यक्तेन अर्थबोधः जायते इति वक्तव्यम्। वर्णसमूहः इति। एवं समुदायः बोधयितुं न शक्यते इति वदन्ति सिद्धान्तिनः, वैयाकरणाः। कुतः इत्युक्ते वर्णाः उच्यन्ते प्रध्वंसिनः। प्रथमवर्णः उच्चार्यते चेत् तदानीं भवति, द्वितीयवर्णोच्चारणे प्रथमवर्णः नश्यति, तृतीयवर्णोच्चारणे एव उभौ अपि नश्यतः। अन्तिमवर्णोच्चारणवेलायां पूर्वतनाः वर्णाः सर्वेपि नश्यन्ति। तत्र वर्णसमुदायः कथं भवति, वर्णसमुदायः वाचकः इत्यपि कथं भवति? एवञ्च वर्णानां प्रत्येकं वाचकत्वं न सम्भवति, वर्णसमुदायस्यापि वाचकत्वं न सम्भवति इति चेत् कः वाचकः इति प्रश्नः अवशिष्टः। अत एव मञ्जूषायां कोऽसौ शक्त्याश्रयः शब्दः इति प्रश्नेन आरम्भः कृतः स्फोटनत्रयस्य। कोऽसौ शक्त्याश्रयः शब्दः।
शक्तिः शब्दे वर्तते। शक्तिः नाम अर्थबोधनसामर्थ्यम्। आलङ्कारिकग्रन्थेषु अभिधा इति उच्यते। इदं पदम् अमुमर्थं बोधयतु इति इच्छाशक्तिः इति नैयायिकाः वदन्ति। वाच्यवाचकभावः सम्बन्धान्तरमेव शक्तिः इति वैयाकरणाः वदन्ति। यथा कथञ्चित् भवतु, परन्तु अयं शब्दः अस्य अर्थस्य बोधकः। अयं शब्दः अस्य अर्थस्य बोधकः चेत् शब्दे बोधकत्वमस्ति, अर्थे बोध्यत्वमस्ति। शब्द अर्थयोः वाच्यवाचकभावः सम्बन्धः, शक्तिः सम्बन्धः। शक्तिसम्बन्धेन पदविशिष्टः अर्थः। तर्हि शक्तिः पदे अस्ति वा अर्थे अस्ति वा इति चेत् शक्तिः पदेपि अस्ति अर्थेपि अस्ति, परन्तु सम्बन्धः भिद्यन्ते। शक्तिनिरूपकं पदं, शक्ति आश्रयः, शक्तिविषयः अर्थः। अत एव लोके शक्तं पदम् इत्युच्यते, शक्यः अर्थः इत्युच्यते। शक्यः शब्दः इति नोच्यते, शक्यः अर्थः, शक्तं पदम्। एवञ्च शक्तिनिरूपकं पदं, शक्तिविषयः अर्थः इति पदस्य अर्थस्य च विभागः। एवञ्च शक्तिः इत्युक्ते पदपदार्थयोः सम्बन्धः, वाच्यवाचकभावः। तादृशशक्तिः कुत्र अस्ति इति विचार्यते इदानीं। शक्ति आश्रयः कः? न च वर्णाः प्रत्येकं, केवलं वर्णेषु शक्तिः पर्याप्तसम्बन्धेन न विद्यते। शक्तिपर्याप्तं, शक्तियक्तेः पर्याप्ति अधिकरणं वर्णः न भवति, नापि वर्णसमुदायः। कुतः इति चेत् वर्णसमुदायः अप्रत्यक्षः। तथा न भवति। पूर्वपूर्ववर्णानुभवजन्यसंस्कारसहकृत चरमवर्णेन अर्थबोधः जायते। एवम् अव्यवहितोत्तरत्वसम्बन्धेन पदप्रत्यक्षम् उपपादयितुं शक्यते इति काचन शङ्का कृता। तदनन्तरं तस्य समाधानं वदति नागेशः। एवं पदप्रत्यक्षम् उपपाद्यते, परन्तु पदं तु न विद्यते। पदस्य प्रत्यक्षम् एवं प्रक्रियाम् आश्रित्य उपपादयितुं शक्यते, परन्तु पदं तु नास्ति। एवञ्च अविद्यमाने पदे शक्त्याश्रयत्वम् अङ्गीक्रियते चेत् तत् कथं भवति इत्यत्र लोकदृष्टान्तं उदाहरति। नष्टो घटो जलवान्, नष्टः घटः जलवान्। पूर्वम् आसीत् घटः, स च नष्टः। इदानीं तादृशघटेन जलम् आहर्तुं शक्यते वा? तादृशघटे जलं स्थापयितुं शक्यते वा? घट एव नष्टः, तत्र जलस्थापनं कथं भवति? अतः नष्टो घटो जलवान् इति प्रतीतेः प्रामाण्यं स्यात्। एवम् अविद्यमानं पदं शक्त्याश्रयः कथं भवति? पदमेव नास्ति, तत्र शक्तिः कथं भवति इति विचार्यते चेत् तथा न। तादृशवर्णैः स्फोटः अभिव्यज्यते। एवञ्च तादृशस्फोटः स्थिरः, नित्यः, अखण्डः, विभुः। तादृशस्फोट एव अर्थबोधकः इति प्रक्रियाम् अनुसरन्ति वैयाकरणाः। एवञ्च शब्दानां न च वर्णानां प्रत्येकं वाचकत्वं, नापि वर्णसमुदायस्य वाचकत्वं, किन्तु तादृशवर्ण अभिव्यञ्जस्य स्फोटस्य वाचकत्वम् इति स्वीकुर्वन्ति वैयाकरणाः। अतः स्फोटः आवश्यकः भवति। एवञ्च वाचकः कः इत्युक्ते स्फोटः एव वाचकः। तादृशस्फोटस्य अभिव्यञ्जकाः ध्वनयः। स्फोटस्य अभिव्यक्त्यर्थं ध्वनयः स्वीकृताः। आलङ्कारिकग्रन्थेष्वपि ध्वन्यालोकः इति कश्चन ग्रन्थः अस्ति। ध्वन्यालोकग्रन्थे आनन्दवर्धनाचार्यः लिखति। तत्र बुधैः वैयाकरणैः स्फोटरूपव्यङ्ग्यव्यञ्जकस्य ध्वनिरिति व्यवहारः कृतः इति लिखति। स्फोटरूपं यद् व्यङ्ग्यं तद् व्यञ्जकस्य ध्वनिः इति व्यवहारः। स्फोटरूपव्यङ्ग्यव्यञ्जकस्य ध्वनिरिति व्यवहारः कृतः इति। एवञ्च ध्वनिः इत्युक्ते वैखरी वाक् इति स्वीकृतम्। वैखरी वाग्भिः, वैखरी वाचा अर्थात् वर्णैः, अस्माभिः उच्चार्यमाणैः वर्णैः स्फोटः अभिव्यज्यते। तादृशस्फोट अभिव्यक्त्यर्थम् अस्माभिः वैखरी वाक् प्रयुज्यते। वैखरी वाचा अभिव्यक्ता या मध्यमा वाग् भवति, तादृशमध्यमायां यः नादांशः स एव स्फोटः इति स्वीक्रियते। एवञ्च तस्य नित्यत्वात् अर्थबोधकत्वं सिद्ध्यति। तत्र वर्णसमुदायो वा वाचकः न भवति। अतः स्फोटे व्यञ्जक
वैजात्यात् स्फोटे वैजात्यमेव भासते। वस्तुतस्तु स्फोटः नाना न भवति, स्फोटः एक एव। इदानीं पश्यन्तु, उदाहरणार्थं स्फटिकं स्वीकुर्वन्तु। स्फटिके जपाकुसुमसन्निधानं वर्तते चेत् लौहित्यं भासते। एवञ्च जपाकुसुमसन्निधानवशात् स्फटिके लौहित्यं भासते। वस्तुतः लोहितस्फटिकः इति प्रतीतिर्जायते, परन्तु स्फटिकं न लोहितं। स्फटिके रक्तरूपं नास्ति। स्फटिकं तु स्वच्छतया वर्तते, श्वेतरूपेण भाव्यं, श्वेतरूपेण सह एव वर्तते। परन्तु लोहितस्फटिकः इति प्रतीतिः वर्तते। लोहितस्फटिकः इति प्रतीतिः उपाधिवशात् जायते। एवं स्फोटः, अयं स्फोटः कत्वा गत्वादि धर्मविशेषैः युक्तः भवति। अतः ककारः, दकारः, ठकारः इत्येवं रीत्या भिन्नः इव भाति। परन्तु स्फोटे वैजात्यं नास्ति, नानात्वं नास्ति। स्फोटे वैजात्यं कथं भवति इत्युक्ते व्यञ्जकरूपप्रतिबिम्बनात् तद्रूपरक्षितत्वं भवति। यथा जपाकुसुमसन्निधाने जपाकुसुमनिष्ठं लौकित्यं स्फटिके भासते, तद्वत् ध्वनिनिष्ठं वैजात्यं वर्णेषु आरोप्यते। ध्वनयः विजातीयाः भवन्ति। विजातीयध्वनिभिः व्यक्तः स्फोटः अपि विजातीय एव भासते, न तु विजातीयः, न तु नाना। स्फोटस्य एकविधत्वमेव। तत्र उदाहरणान्तरं भवति। चन्द्रः अस्ति, चन्द्रप्रतिबिम्बः जलेषु भासते, तरङ्गेषु। तत्र तरङ्गानां चाञ्चल्यमस्ति। चन्द्रः अपि चञ्चल इव भासते, परन्तु चाञ्चल्यं चन्द्रे नास्ति वा? नास्ति, अस्ति वा न वा? चन्द्रः चञ्चलः न भवति, चन्द्रः स्थिर एव। चन्द्रप्रतिबिम्बः जलेषु भासते चेत् तरङ्गानां यत् चाञ्चल्यमस्ति तादृशचाञ्चल्यविशिष्टः चन्द्रः अपि चञ्चल एव भाति। अतः उपाधिवशात् अयं भासते, परन्तु चाञ्चल्यं नास्ति चन्द्रे, जले एव चाञ्चल्यम् अस्ति, परन्तु चन्द्रस्यापि चञ्चलत्वेन ग्रहणं भवति। एवं स्फटिकस्य लौहित्यं नास्ति, परन्तु उपाधेः विद्यमानं लौहित्यं स्फटिके भातं भवति इति कृत्वा लोहितस्फटिकः इति भवति। तथैव एकस्मिन्नेव मुखे मणिकृपाणदर्पणादि अभिव्यञ्जकवशात् विभिन्न प्रतीतिः भवति। मणिः, कृपाणः, एवं दर्पणम् इत्यादि रीत्या। दर्पणः इत्युक्ते दर्पणं तु दर्पणे प्रतिबिम्बम् अन्यादृशं वर्तते, एवं मणौ प्रतिबिम्बः अन्यादृशः वर्तते, कृपाणे प्रतिबिम्बः अन्यादिषु वर्तते। कदाचित् दैर्घ्यं, कदाचित् वर्तुलत्वम् इत्यादि गुणाः भासन्ते, परन्तु वस्तुतः तत्र केऽपि गुणाः न सन्ति। अविकृतेपि एकस्मिन्नेव मुखे, मुखं वर्तुलतया दृश्यते एकस्मिन् दर्पणे, मुखं कृपाणे तु दीर्घतया दृश्यते। उपाधौ विद्यमानाः धर्माः अत्रापि भासन्ते इत्येव भवति। एवञ्च अनेककालिकवैखरी अभिव्यक्ते स्फोटे औपाधिकं नानात्वम्। एवञ्च किम् आगतं? स्फोटः एकविधः, स्फोटः विभुः अखण्डः, तत्र वैजात्यं नास्ति, परन्तु उपाधिषु वैजात्यमस्ति। एवञ्च उपाधिव्यङ्ग्यः तत्र प्रभेदः। एवञ्च स्फोटस्य व्यञ्जकरूपरूचिता इति वर्तते। इदानीं स्फोटं ये नाङ्गीकुर्वन्ति तेषां मते वाचकत्वं कस्य इति वक्तव्यं। वैयाकरणास्तु स्फोटम् अङ्गीकुर्वन्ति, स्फोटः एव वाचकः इति स्वीकुर्वन्ति। येनोच्चारितेन काकदकुशविषाणिनां सम्प्रत्ययो भवति सशब्दः इति भाष्ये उक्तम्। तदनन्तरम् अथवा प्रतीतपदार्थको लोके ध्वनिश्शब्दः इति वर्तते। ध्वनिशब्दः, ध्वनिः नाम वैखरीध्वनिः। शब्दः इत्युक्ते स्फोटशब्दः इति वैयाकरणानाम् अभिप्रायः। ध्वनिशब्दः इति तत्र यदा उक्तं तदा प्रतीतपदार्थकः, प्रतीतः पदार्थः यस्मात् सः प्रतीतपदार्थकः, यस्य उच्चारणेन पदार्थः अभिव्यक्तः भवति सः ध्वनिविशेषः स्फोटः। प्रतीतपदार्थको लोके ध्वनिशब्दः इति अन्यव्याख्यानं कैयटेन प्रदर्शितमस्ति। भाष्ये अपि इयं पङ्क्तिः वर्तते, अथवा इत्यादिना प्रदर्शिता भवति। तत्र स्फोटं ये नाङ्गीकुर्वन्ति, वर्णानां वाचकत्वं स्वीकुर्वन्ति, तेषां मते वाचकत्वं पूर्वोक्तरीत्या प्रष्टव्यं। तत्र प्रत्येकं वर्णानां वाचकत्वं वा
समुदितानां वा इति वर्तते। तत्र प्रत्येकवर्णानां वाचकत्वस्वीकारे द्वितीयादिवर्णोच्चारणं व्यर्थं भवति। उच्चरितप्रध्वंसिनां यौगपत्यं न सम्भवति इति द्वितीयपक्षोऽपि नाङ्गीकुरुते। एवम् अस्तु प्रत्येकं वर्णानाम् अर्थवत्वं भवतु को दोषः इति चेत् व्याकरणप्रक्रियारीत्या तत्र अर्थवत्वं स्वीकृतं चेत् तत्रापि प्रातिपदिकत्वम् आगतं। भवद्भिः अर्थवत्सूत्रं पठितं किल, प्रत्येकं वर्णानाम् अर्थवत्वे तस्यापि अर्थवत्वेन प्रातिपदिकत्वं भवति। प्रातिपदिकत्वे धनं वनम् इत्यादौ प्रतिवर्णस्य अर्थवत्वे नलोपाद्यापत्तिः इति दोषणं दत्तं। धनशब्दे नकारस्यापि प्रातिपदिकत्वं, तर्हि नलोपः प्रातिपदिकान्तस्य इति सूत्रेण प्रातिपदिकान्तस्य नकारस्य लोपः स्यात्। एवञ्च धनं वनम् इत्यादौ नलोपाद्यापत्तिः इति दोषः प्रदर्श्यते वैयाकरणे। अतः प्रत्येकं वर्णानाम् अर्थवत्वं नाङ्गीकरणीयम्। समुदितानाम् इत्युक्ते उच्चरितप्रध्वंसिनां वर्णानां यौगपत्यं पौर्वापर्यन्त्य असम्भवी। एवञ्च वर्णाः नित्याः इति ये वदन्ति तेषां मतेपि अभिव्यक्तेः क्षणिकत्वमेव। एवञ्च युगपत् एकस्मिन् काले अनेके वर्णाः भवितुं नार्हन्ति। अयं च अपरोपि दोषः प्रदर्श्यते। व्याकरणप्रक्रिया इति कृत्वा इको यणचीत सूत्रं भवद्भिः पठितं किल, यणादेशविधायकं सूत्रं। सूत्रस्य अर्थः कः? इकः यण् अचि, इकः स्थाने यण् स्यात्, अचि संहितायां विषये। अचि इति सप्तम्यन्तं पदं, तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषया अव्यवहितस्य पूर्वस्य इत्यर्थः लभ्यते। एवञ्च आज अव्यवहितस्य पूर्वस्य इकः स्थाने यण् स्यात् इति सूत्रार्थः वर्ण्यते अस्माभिः। सुधी उपास्यः चेत् अच् नाम उपास्यः इति सूत्रे पदे विद्यमानः उकारः। तद् अव्यवहितपूर्वं वर्तते यः इक् सुधी शब्दे ईकारः, तस्य ईकारस्य यणादेशः शुद्धुपास्यः इति यणादेशसन्धिः इत्युच्यते खलु। तत्र ईकारः पूर्वः, उकारः परः, अयमस्मात् पूर्वः अयमस्मात् परः इति पौर्वापर्यं वर्तते खलु। कथं? द्वयोर्वर्णयोः एककाले स्थितिः वर्तते चेत् अयं पूर्वः अयं परः इति वक्तुं शक्यते। परन्तु इकारोच्चारणवेलायाम् उकारः नोत्पन्नः, तदनन्तरम् उकारः यदा उच्चार्यते तदा इकारः नष्टः। एवञ्च एकः वर्णः नष्टः, अपरः तदा तावता नोत्पन्नः, अनन्तरं द्वितीयवर्णोत्पत्तिवेलायां पूर्ववर्णः नष्टः। एवञ्च अनयोः एकः नष्टः एकः विद्यमानः, तयोर्मध्ये अव्यवहितत्वं सम्बन्धः कथं भवति? नष्टविद्यमानयोः पौर्वापर्यं न सम्भवति। अयं पूर्वः अयं परः इत्युच्यते। अयम् इति इदं शब्देन प्रयोगः दृश्यते। इदं शब्दः प्रत्यक्षविषयः। अस्माभिः यत् प्रत्यक्षतया दृश्यते तदेव इदं वस्तु अयं पदार्थः इति वक्तुं शक्नुमः। यत् नष्टं वस्तु नष्टं पदार्थम् अयम् इति कथम् उल्लिखामः? एवञ्च नष्टस्य इदमापरामृश अयोगात् इति दोषणं दत्तं। नष्टस्य प्रत्यक्षविषय इदमापरामृशायोगात्। तथा च वर्णो न वर्णो वर्णस्य सहायः। एवञ्च पूर्ववर्णनाशोत्तरं द्वितीयः वर्णः उत्पद्यते, तत्र तदानीं तद्ध्वंसानन्तरम् अपरो वर्णः प्रयुज्यते इत्येव दृश्यते। एवञ्च अयं पूर्वः अयं परः इति अभिलापः न सम्भवति, नष्टस्य इदमापरामृशायोगात् इति दोषः। एवञ्च अनयोर्मध्ये एकः नष्टः एकः विद्यमानः, तयोः कश्चन अव्यवहितपूर्वत्वम् अव्यवहितोत्तरत्वं सम्बन्धः इति उच्यते। अतः अयं सम्बन्धः अपि न वक्तुं शक्यते। द्वयोः विद्यमानयोः सम्बन्धः वक्तुं शक्यते। एकः नष्टः एकः विद्यमानः इति चेत् तयोर्द्वयोः अव्यवहितोत्तरत्वं सम्बन्धः इति कथं वक्तुं शक्यते? अतः सम्बन्धः उपपादयितुं न शक्यते। अतः वर्णानां प्रत्येकं समुदितानां वा वाचकत्वम् इति पक्षः सुतरां निराकृतः। स्फोटवादे तु इदं कथम् उपपद्यते इति पश्यामः। अत्रापि सुधी उपास्यः इति स्थिते ईकारस्य यणादेशः कर्तव्यः खलु। स्फोटवादे ईकारस्य उकारे परे यणादेशः कथं भवति? द्वयोः योगपद्यम् अत्रापि नास्ति खलु। अस्मत्पक्षे योगपद्यं न सम्भवति इति भवन्तः वदन्ति, भवतां पक्षे योगपद्यं कथम् उपपादयितुं शक्यते इति ते पृच्छन्ति चेत्
वैयाकरणाः कीदृशं समाधानं वदेयुः इति चेत् अस्माकं चित्तभित्तौ दैशिक एव तदुत्तरत्वग्रहसम्भवात्। अस्माकम् एकवर्णेन एकः संस्कारः जातः, स च वर्णायन्यः संस्कारः चित्ते स्थिरः भवति, तावत्पर्यन्तं स्थिराः भवन्ति। संस्काराः स्थिराः, वर्णः उत्पद्यते नश्यति च, वर्णजन्यः संस्कारः स्थिरः, संस्कारः चित्ते वर्तते। एवञ्च चित्ते विद्यमानः संस्कारजन्यः उत्तरग्रहः भवति। वर्णानां बौद्धमेव पौर्वापर्यम्। इदं च संहितासंज्ञासूत्रे भाष्ये स्पष्टं। संहितासंज्ञासूत्रं नाम संहितासंज्ञाविधायकं सूत्रं वदन्ति वा? परसन्निकर्षः संहिता इति संहितासंज्ञायाः विधायकं सूत्रं संज्ञाप्रकरणे एव अस्ति। परसन्निकर्षः संहिता। परः सन्निकर्षः नाम वर्णानाम् अतिशयितः सन्निधिः संहितासंज्ञः स्यात् इत्युच्यते। तत्र उच्चरितप्रध्वंसिनां वर्णानां पौर्वापर्यं योगपद्यं न सम्भवति इति प्रश्नः वर्तते खलु। तस्य समाधानं स्फोटवादिनः वैयाकरणाः कथं समाधानं कुर्युः इति चेत् तत्र भाष्ये वर्तते, बुद्धौ कृत्वा सर्वाश्चेष्टाः कर्ता धीरस्तत्त्वन्नीतिः शब्देन अर्थान् वाच्यान् दृष्ट्वा बुद्धौ कुर्यात् पौर्वापर्यम्। बुद्धिविषयमेव पौर्वापर्यम् इति भाष्ये। बुद्धौ कुर्यात् पौर्वापर्यम्। बुद्धौ नाम बुद्धिगतं पौर्वापर्यं वा इत्युक्ते न, बुद्धिस्थशब्दविषयं पौर्वापर्यम्। अतः उच्चार्यमानः शब्दः अन्यः, तेन शब्देन बुद्धौ संस्काररूपेण स्थितः शब्दः अन्यः। तत्र बुद्धिस्थः शब्दः नित्यः स्थिरः, तत्र पौर्वापर्यं सम्भवति। बुद्धौ बुद्धिविषयशब्देषु पौर्वापर्यं सम्भवति। अतः बुद्धौ कृत्वा सर्वाः चेष्टाः कर्ता धीरः तत्त्वन्नीतिः इति पदं वर्तते। तत्त्वन्नीतिः इत्यस्य व्याख्याने मञ्जूषायाम् अर्थं लिखितवान् नागेशः, सर्वविषयव्यापि बुद्धिः। तत्त्वविषयः तत्त्वन्नीतिः नाम सर्वविषयव्यापि बुद्धिः। बुद्धिः सर्वेषु विषयेषु व्याप्नोति, अतः सर्वान् विषयान् बोधयति। शब्देन अर्थान् वाच्यात् दृष्ट्वा बुद्धौ कुर्यात् पौर्वापर्यम् इति संहितासंज्ञायां भाष्यकारैः प्रदर्शितम्। एवञ्च उच्चरितेषु वर्णेषु द्वितीयोच्चारणे प्रथमः नष्टः, तृतीयोच्चारणे द्वितीयः नष्टः इत्यपि इति वर्तते। पौर्वापर्यं न सम्भवति इति शङ्का यद्यपि कृता सा च युक्तैव, परन्तु बुद्धौ पौर्वापर्यं भवति। बुद्धिविषयपौर्वापर्येणैव यणादि आदेशविधानं सङ्गच्छते। एवञ्च अस्मिंस्तावत् शब्दे अयं वर्णः पूर्वः, अयं वर्णः परः। तत्र भाष्ये एष मनुष्यः प्रेक्षापूर्वकारी भवति, सः पश्यति। अस्मिन्नर्थे अयं शब्दः प्रयोक्तव्यः। प्रेक्षापूर्वकारी इत्युक्ते आलोचनापूर्वकं यः व्यवहारं करोति सः प्रेक्षापूर्वकारी मनुष्यः। यः प्रथमम् आलोच्य बुद्धौ आलोच्य तदनन्तरं व्यवहरति। अस्मिन्नर्थे अयं शब्दः प्रयोक्तव्यः। अस्मिन् शब्दे अयं वर्णः पूर्वम् उच्चारणीयः, अस्मिन् अयं वर्णः, ततः अयं वर्णः, ततः अयं वर्णः, एवञ्च पौर्वापर्यं सन्निकर्षः इत्यादिकं सर्वं बुद्ध्वावेव कल्प्यते इति वर्तते। एवञ्च इकोयनचि इत्यादि शास्त्रोपयोगी पौर्वापर्यं व्यवहारः बुद्धिस्थशब्दे एव सम्भवति। अतोपि स्फोटः अङ्गीकर्तव्यः। पौर्वापर्यं व्यवहारः न सम्भवति चेत् इकोयनचि शास्त्रप्रवृत्तिः न सम्भवति। यथा आदेशसंज्ञाशास्त्राणां यदा उपयोगः सन्धिकार्येषु वर्तते, सन्धिकार्यं कर्तव्यं, सन्धिकार्यं च पौर्वापर्यं निमित्तीकृत्य जायते। पौर्वापर्यव्यवहारः अयुक्तः, एवञ्च सन्धिकार्यं न भवति, शुक्षुपास्यः इति रूपं न सिद्ध्यति। एवञ्च तद्वत् दोषः, शास्त्रमेव इदम् अनर्थकं भवति इति प्रश्नः भवति। तदर्थं समाधानतया बुद्धौ कुर्यात् पौर्वापर्यम् इति वदति। एवमपि कश्चन प्रश्नः आगच्छति। इको यणचि इत्युक्ते वर्णः ईकारः यकाररूपेण
परिणमते अथवा ईकारस्य यकारः आदेशः भवति इति उक्तम्। एवञ्च वैयाकरणानां शब्दविच्यतावादः अभिप्रेतः ईकारः यदा नष्टः यकारः उत्पन्नः इति उच्यते चेत् तर्हि वर्णानां विकारः दृश्यते, प्रकृतिविकृतिभावः दृश्यते। अतः अनित्यत्वमेव आगच्छति, शब्दनित्यत्वं कथं भवति इति प्रश्नः भवति। तत्र समाधानं भवति इकारबुद्धिप्रसङ्गे यकारबुद्धिः कर्तव्या इति बुद्धिविपरिणामः स्वीकर्तव्यः। अयमर्थः स्थानिवत्सूत्रे भाष्ये स्पष्टः। एवञ्च परसन्निकर्षसंहिता इति सूत्रे भाष्ये बुद्धिविषयं पौर्वापर्यम् उक्तम्। स्थानिवत्सूत्रे भाष्ये उद्बुद्धिप्रसङ्गे यण्बुद्धिः कर्तव्या इति बुद्धिविपरिणामः प्रदर्शितः। एवञ्च अयं सर्वोऽपि विचारः स्फोटाङ्गीकारे एव सम्भवति, जन्यवर्णेषु न सम्भवति। अन्योपि विषयः अस्ति, तपरस्तत्कालस्य इति सूत्रमस्ति खलु। तपरः तत्कालस्य इति सूत्रं ज्ञातं वा, स्मृतं वा? तस्य अर्थः कः? तपरः तत्कालस्य। एकं यन्त्रं स्वीकुर्वन्तु। तपरस्तत्काल तपरः इत्यस्य विग्रहः कथं? तपरो यस्मात् तात्परश्च द्विविधः विग्रहः। तः परः यस्मात् सः तपरः इति एकः विग्रहः। तादपि परस्तपरः इति पंचमी तत्पुरुषसमासः अपरः। उदाहरणं तु वृद्धिरादैच् इत्यत्रैव वृद्धिः आत् ऐच् वर्तते खलु। आदैच् इत्यत्र आकारात् अनन्तरं तकारः वर्तते। एवञ्च तः परः यस्मात् सः इत्युक्ते आकारः तपरः भवति। तादपि परस्तपरः इत्युक्ते तकारात् परः ऐच् भवति, ऐज् अपि तपरः भवति। उभयविध अर्थस्वीकारणार्थमेव तपरः इति संग्रहेण उक्तम्। एवञ्च कौमुद्यां विवृतमेतत्। तकारः पतः परो यस्मात् स च तात् परश्च इत्यार्यमाणः तपरः इत्यस्य अर्थः। तत्कालस्य इत्यर्थः कः? तत्कालस्यैव ग्राहको भवति। अर्थात् ह्रस्ववर्णाद् अनन्तरं तकारः श्रूयते चेत् तादृशवर्णः ह्रस्वानामेव षण्णां ग्राहकः भवति, न तु दीर्घानां प्लुतानां च। अत् इत्युच्यते चेत् ह्रस्वः आकारः। ह्रस्वः आकारः कतिविधः? षड्विधः। ज्ञातं वा? एकः अकारः षड्विधः कथं भवति? ह्रस्वः आकारः षड्विधः, दीर्घः आकारः षड्विधः, प्लुतस्य आकारः षड्विधः। तत्र प्रथमतः एव संज्ञाप्रकरणे एव अयं विषयः दत्तः खलु, प्रदर्शितः। ह्रस्वः दीर्घः प्लुतः इति भेदाः। ह्रस्वस्यापि उदात्तः अनुदात्तः स्वरितः इति त्रयो भेदाः। त्रयाणामपि अनुनासिकः निरनुनासिकः इति द्वौ भेदम्। एवञ्च आहत्य ह्रस्वः षड्विधः, दीर्घः षड्विधः, प्लुतस्य षड्विधः इत्येवं क्रमेण वर्तते। एवञ्च तत्कालस्य ग्राहको भवति इत्यस्य अर्थः कः इत्युक्ते षण्णां ह्रस्व अनन्तरं तपरः उच्यते चेत् तपरः ह्रस्वः अवर्णः, ह्रस्वानां षण्णां ग्राहकः, न तु दीर्घानां प्लुतानां च। एवञ्च आदैच् इत्यत्र दीर्घात् अनन्तरं तकारः श्रूयते चेत् तत् दीर्घानामेव ग्रहणं भवति, ह्रस्वस्य प्लुतस्य च ग्रहणं न भवति। एवञ्च वृद्धिसंज्ञा दीर्घाणामेव, न तु ह्रस्वस्य अवर्णस्य न तु प्लुतस्यापि। एवञ्च त्रिमात्रचतुर्मात्राणां स्थाने त्रिमात्रचतुर्मात्राः आदेशाः मा भूवन्निति प्रकरणं कृतम् इति सार्थक्यं प्रदर्श्यते भाष्यकार्यैः। अस्तु, इदानीं प्रश्नः भवति, एवं ह्रस्वः दीर्घः प्लुतः इत्यादयेव भेदाः ये वर्तन्ते, तद्वदेव द्रुतवृत्तिः, मध्यमवृत्तिः, विलम्बितवृत्तिः इत्यपि भेदाः सन्ति। एकं वर्णं शीघ्रम् उच्चारयति एकः, विलम्बेन उच्चारयति अपरः, मध्यमावस्थायाम् उच्चारयति अन्यः। द्रुतवृत्तिः, मध्यमवृत्तिः, विलम्बितवृत्तिः इति वृत्तित्रयम्। तत्रापि तेषाम् उपयोगः वर्तते। अभ्यासार्थे द्रुता वृत्तिः, मध्यमा चिन्तने स्मृता, अध्यापनैवे वेदानां वृत्तिनिष्ठा विलम्बिता। पाठनं तु शनैः शनैः भवेत्, चिन्तनं तु शीघ्रम्, अस्माभिः शीघ्रं भवेत्। अभ्यासः कर्तव्यश्चेत् विलम्बेन क्रियते चेत् महान् समयः अपेक्षितः। अभ्यासार्थे द्रुता वृत्तिः, अध्यापने विलम्बिता वृत्तिः इत्येवं वृत्तीनां व्यवस्था कृता। इदानीम् अत्र प्रश्नः भवति,
यस्यां वृत्तौ तपरकरणं कृतं तस्यामेव वृत्तौ विद्यमानानां वर्णानां ग्रहणं भवति। अन्यत्र वृत्तौ तत्कालः न भवति इति कृत्वा ग्रहणं न भवति। इयं शङ्का कृता। धृतायां तपरकरणे मध्यमविलम्बितयोरुपसङ्ख्यानं कालभेदात् इति वार्तिकं कात्यायनप्रणीतं वार्तिकं तपरसूत्रे अस्ति। तपरस्तत्कालस्य इति सूत्रे धृतायां तपरकरणे मध्यमविलम्बितयोरुपसङ्ख्यानं कालभेदात् इति कालभेदः अस्ति इति कृत्वा तत्र तपरत्वं नास्ति इति तत्र इदं न भवति, अतः मध्यमविलम्बितयोरपि भवति इति वक्तव्यं भवति इति प्रश्नः कृतः। अतः तत्र समाधानं किं वक्तव्यम् इति चेत् न तथा न भवति। स्फोटस्य व्यञ्जकः ध्वनिः भवति। ध्वनिः द्विविधः, प्राकृतः ध्वनिः, वैकृतः ध्वनिः। प्राकृतः ध्वनिः एव कालस्य भेदकः भवति। वैकृतध्वनिना स्फोटाभिव्यक्तेः पौनःपुन्येन जायमानतया तावत् कालिकत्वं न भवति। अतः नित्यम् अजन्यं स्फोटमादाय एव तदुपपत्तिः कार्या इति समर्थितं भाष्यम्। धृतायां तपरकरणं मध्यमविलम्बितयोरुपसङ्ख्यानं कालभेदात् इति दूषणे प्राप्ते सिद्धं तु अवस्थिता वर्णाः वक्तुः चिराचिरवचनाद् वृत्तयो विशिष्यन्ते। चिराचिरत्वं नाम उदाहरणार्थम् एकम् उदाहरणं पश्यामः। एकेन मार्गेण वयं गच्छामः। मार्गः एक एव भवति। तत्र कश्चन पुरुषः तस्मिन् मार्गे शीघ्रं गच्छति, कश्चन शनैः गच्छति, कश्चन मध्यममार्गेण गच्छति। एवञ्च गमनक्रियाजन्यत्वम् उपचय अपचय वा कश्चन शीघ्रगामी भवति, कश्चन मन्दगामी भवति। तत्र गमनक्रियायां भेदः अस्तु, मार्गे सः भेदः भवति वा न वा? सः शीघ्रं गच्छति इति कृत्वा मार्गः अन्यादिशः भवति, तत्र शनैः गच्छति इति कृत्वा मार्गः अन्यादिशः भवति इति न भवति खलु। एवं वर्णाः भवन्ति, वर्णानाम् उच्चारणं तु उच्चारणक्रियायां भेदः अस्ति। शनैः उच्चारणं, शीघ्रम् उच्चारणम् इत्यादिरीत्या उच्चारणक्रियायां भेदाः भवन्ति, परन्तु वर्णेषु भेदः न भवति। यथा गमने भेदः अस्ति वा अस्तु नाम, परन्तु मार्गे भेदः न भवति। गमने भिन्नेपि मार्गः एकविध एव। एवम् उच्चारणक्रियायाः अभिव्यक्तिः जायते, वर्णास्तावत् मिथ्या एव इति समाहितं भाष्यम्। एवञ्च द्रुतमध्यमविलम्बितवृत्तीनाम् इति चेत् तत्र स्फोटः एक एव। अयञ्च स्फोटः लाघवात् एकः नित्यः विभुः इत्येवं वक्तव्यं भवति। तर्हि शब्दस्य अन्यत्र भाष्ये एकं वाक्यं युज्यते। श्रोत्रोपलब्धिः बुद्धिनिर्ग्राह्यः प्रयोगेन अभिज्वलितः आकाशदेशः शब्दः इति एकं वाक्यं। श्रोत्रोपलब्धिः बुद्धिनिर्ग्राह्यः प्रयोगेन अभिज्वलितः आकाशदेशः शब्दः इति भाष्ये पङ्क्तिः अस्ति। शब्दः कीदृशः इति चेत् सः श्रोत्रोपलब्धिः इति एकं विशेषं। श्रोत्रेन्द्रियेण उपलब्धिः नाम प्रत्यक्षं, श्रोत्रग्राह्यः। नैयायिकादि तर्कसङ्ग्रहे श्रोत्रग्राह्यो गुणः शब्दः इति शब्दस्य लक्षणं वदति। श्रोत्रग्राह्यः गुणः शब्दः। चक्षुर्ग्राह्यं गुणं रूपं वदन्ति। चक्षुर्मात्रग्राह्यो गुणो रूपं, श्रोत्रग्राह्यो गुणः शब्दः इत्यादिकं लक्षणानि कथयन्ति ते नैयायिकाः। अत्र श्रोत्रोपलब्धिः इति चेत् उपलब्धिः श्रोत्रग्राह्या कथं भवति इति चेत् वर्णेषु ककारे कत्वजातिर्वर्तते, गकारे गत्वजातिर्वर्तते, ठकारे तत्वजातिर्वर्तते। एवञ्च कत्वगत्वादिरूपधर्मेण श्रोत्रग्राह्यत्वम् इति श्रोत्रोपलब्धिः तत्तद्वर्णवृत्ति धर्मेण। बुद्धिनिर्ग्राह्यः इति पदस्य अर्थः कः इति बुद्धौ ज्ञातः बुद्धिनिर्ग्राह्यः। एवञ्च तदभिव्यक्तिः पदादिरूपेण अभिव्यक्तिः। प्रथमतः श्रोत्रे तावत् ककारः एवं गकारः औकारः विसर्गः इत्येवं रूपेण श्रोत्रे भासते, श्रोत्रोपलब्धित्वम्। अनन्तरं बुद्धौ निर्ग्राह्यता भवति। बुद्धिनिर्ग्राह्यत्वं तु पदरूपेण भवति।
एवञ्च श्रोत्रोपलब्धिः बुद्धिर्ग्राह्यः इति पुनरुक्तं न भवति। श्रोत्रोपलब्धित्वं तत्तद् वर्णधर्मरूपेण, एवं बुद्धिर्ग्राह्यत्वं पदरूपेण, एवञ्च प्रयोगेन अभिज्वलितः इति चेत् तत्र वर्णोत्पत्तिवादिनां अनेके मार्गाः सन्ति। ते वर्णः उत्पद्यते चेत् यदा यत्र वर्णः उत्पद्यते तस्मात् प्रदेशात् श्रोत्रपर्यन्तं वीचीतरङ्गन्यायेन कदम्बमुकुलन्यायेन वा शब्दधारा जायते इति नैयायिकानां प्रक्रिया। सा प्रक्रिया तु गौरवग्रस्ता भवति। अतः अस्माकं मते अखण्डस्फोटरूपपदादिप्रत्यक्षम् इति अङ्गीक्रियते। बुद्धिर्ग्राह्यता उक्ता। तत्र शब्दः इति एकवचनं प्रदर्शितम्। वर्णास्तु बहुविधाः वर्तन्ते, भिन्नभिन्नाः वर्तन्ते खलु। श्रोत्रोपलब्धिः बुद्धिर्ग्राह्यः, प्रयोगेन वैखरीप्रयोगेन अभिज्वलितः आकाशे वर्तमानः शब्दः इति एकवचनेन प्रयुक्तः। तत्र शब्दः इति एकवचनप्रयोगेन स्फोटस्य एकत्वम् अखण्डत्वं च ध्वन्यते इति वदन्ति वैयाकरणाः। एवञ्च शब्दस्य आकाशदेशत्वं, शब्दस्य एकत्वम्, अभिव्यक्तिः इति चेत् यावद्दूरम् अभिव्यक्तिः चेत् तावद्दूरं पर्यन्तम् उत्पत्तिः इति वर्तते। एवञ्च शब्दः नित्यः इति वदति। कथं तावत्कालं स्थिरं चैनं कः पश्चान् नाशयिष्यति इति कश्चन न्यायः वर्तते। अस्य उपोपादनं कथं वक्तव्यम् इति चेत् सोऽयं गकारः इति लोके प्रत्यभिज्ञा अस्ति। भवद्भिः गकारः उच्चारितः, अहमपि गकारम् उच्चारयामि, स एव गकारः। भाष्ये एकमिन्द्रशब्दः प्रतिशते प्रादुर्भूतः इत्यादिकं वर्णितम्। एकः इन्द्रशब्दः, बहवः विस्तारः, बहूनि यज्ञान् कुर्वन्ति, तत्र प्रतियज्ञम् इन्द्रशब्दः उच्चार्यते। एकः इन्द्रशब्दः इति कथम् उच्यते? तस्मिन् यागे सः यष्टा इन्द्रशब्दम् उच्चारयति, अन्यस्मिन् यागे अन्यत्र प्रदेशे अन्यः इन्द्रशब्दम् उच्चारयति। एवं बहवः बहून् इन्द्रशब्दान् प्रयुञ्जते। तत्र एकः इन्द्रशब्दः कथं भवति? एकः इन्द्रशब्दः क्रतुशते प्रादुर्भूतः इति 100 क्रतवः अनुष्ठीयन्ते। शतेष्वपि क्रतुषु एकः इन्द्रशब्दः कथं भवति इति चेत् सोऽयम् इन्द्रशब्दः, सः तत्र यादृशः इन्द्रशब्दः अत्रापि तादृशे एव इन्द्रशब्दः इति प्रत्यभिज्ञा भवति। एवञ्च दिनान्तरानुभूतस्य इदानीम् अनुभूयमानस्य च वर्णस्य च सोऽयमिति प्रत्यभिज्ञा अस्ति। स एवायं ककारः, स एवायम् इन्द्रशब्दः इति प्रत्यभिज्ञावशात् एकत्वं लभ्यते। एकत्वं लभ्यते चेत् ह्यः एकः शब्दः उच्चारितः, इदानीम् एकः शब्दः उच्चारितः, स एवायम् इति प्रत्यभिज्ञा लभ्यते चेत् सः इदानीं पर्यन्तं स्थास्यति इति वा न वा? ह्यः यः इन्द्रशब्दः उच्चारितः सः तदानीमेव नष्टः इति चेत् सोऽयं गकारः इति कथं भवति? अतः प्रत्यभिज्ञावशात् ऐक्यं वर्तते, तावत्कालं स्थिरत्वं च लभ्यते। एवञ्च तावत्कालं स्थिरं च येनं कः पश्चात् नाशयिष्यति, अनन्तरं कस्य नाशः कथम् इति न्यायेन नित्यत्वं लभ्यते। एवञ्च शब्दानाम् एकत्वं नित्यत्वं च भवति। तर्हि उपलम्भः कथम् इति चेत् कण्ठताल्वादि अभिघातः यत्र वर्तते तत्रैव उपलब्धः। अस्माभिरपि अनुभूतः शब्दः सर्वव्यापिकः वर्तते, आकाशे शब्दः वर्तते। इदानीम् अस्माभिः टीवी वा रेडियो वा आन् क्रियते चेत् तत्र शब्दः श्रूयते, आफ् क्रियते चेत् न श्रूयते। तदानीं शब्दः उत्पन्नः इति उच्यते वा? शब्दस्तु वर्तते एव, आफ् करणानन्तरं शब्दः नष्टः, आन् करणानन्तरं शब्दः उत्पन्नः इति नोच्यते। परन्तु अभिव्यक्तौ इदं कारणं सहकारी कारणं भवति। शब्दः तत्र वर्तते, तस्य उपलम्भः अभिव्यक्तिः इदानीं वर्तते। तद्वदेव शब्दः स्थिरः नित्यः, कण्ठताल्वाद्यभिघातः तस्य अभिव्यञ्जकः। एवञ्च कण्ठताल्वाद्यभिघातेन तादृशशब्दस्य साक्षात्कारः उपलम्भः भवति इति वक्तव्यम्। एवञ्च वर्णोत्पत्तिस्थाने ध्वनिजनकभेर्याघातादेरभावात् ध्वनिर्नास्ति इति वक्तव्यं न वक्तव्यम्। अत एव अस्माकम् अनुभवोऽपि कश्चन वर्तते। वयं वर्णम् उच्चारयितुं प्रयतामहे, तत्र जिह्वायाः अन्तरपातः भवति, तत्र अस्मात् अभिमतः वर्णः बहिः न श्रूयते,
किन्तु ध्वनिमात्रं निष्पद्यते। जिह्वायाः ईषदन्तरपाते ध्वनिः एव उपलभ्यते, वर्णः नोपलभ्यते। अतः तत्र हसितऋतुदाज्जलरोधेन ध्वनिजनकत्वं स्थानादीनां वक्तव्यं भवति। ध्वनिजन्यः स्फोटः। इदानीम् अयं विशेषः। ध्वनिः द्विविधः इत्युक्तं किल। ध्वनिः प्राकृतः वैकृतः इति ध्वनिभेदाः। प्राकृतः ध्वनिः स्फोटस्य अभिव्यक्तिहेतुः, वैकृतः ध्वनिः तु अभिव्यक्तिहेतुर्न भवति। प्राकृताः ध्वनिः स्फोटस्य अभिन्नकालस्य ध्वनिकालानुपातिनः स्वभावतस्तु नित्यत्वात् ह्रस्वदीर्घप्लुतादिषु प्राकृतस्य ध्वनेः कालः शब्दस्य इत्युपचर्यते इति हरिकारिका वर्तते। तत्र प्रधानतया ज्ञातव्यः विषयः वर्तते, स्फोटस्य ग्रहणे हेतुः प्राकृतो ध्वनिरिष्यते। स्फोटस्य ग्रहणे हेतुः प्राकृतो ध्वनिः इष्यते। स्थितिभेदे निमित्तत्वं वैकृतः प्रतिपद्यते। इदानीम् प्रोडक्शन् इति कथयामः खलु। एकस्य वस्तुनः उत्पत्तिः अन्यादृशी, उत्पत्त्यनन्तरं तत्र तस्य अभिव्यक्तिः अन्यादृशी। वर्ण उत्पत्तौ प्राकृतध्वनिः उपकारकः, उत्पन्नस्य वर्णस्य अभिव्यक्तौ वैकृतः ध्वनिः उपकारकः। तदेव उक्तं, स्फोटस्य ग्रहणे हेतुः प्राकृतो ध्वनिरिष्यते। स्थितिभेदे निमित्तत्वं वैकृतः प्रतिपद्यते। शब्दस्य ऊर्ध्वम् अभिव्यक्तेः वृत्तिभेदे तु वैकृताः ध्वनयः समुपोहन्ते। स्फोटात्मा तैर्न भिद्यते इति हरिकारिकायां स्पष्टं वर्तते। एवञ्च स्फोटस्य भेदः प्राकृतध्वनिभिः क्रियते, वैकृतध्वनिभिः स्फोटस्य भेदो नास्ति। चिराचर उपलब्धिजनकः। एवञ्च स्फोटभेदः प्राकृतध्वनिकृतः, कत्वाजन अभिव्यक्तः श्रोत्रग्राह्यः इति पूर्वमुक्तं किल। अतः वैकृतध्वनिभिः स्फोटस्य भेदः नाङ्गीकर्तव्यः। एवञ्च प्रत्यभिज्ञानात् सोऽयं गकारः इति वदति। नैयायिकाः एकं प्रदर्श्य अनित्यत्वं प्रदर्शयन्ति। उत्पन्नो गकारः विनष्टो गकारः इति वदति। ककार क उत्पन्नः, ग उत्पन्नः, उत्पन्नः कः, विनष्टः कः इति न्यायसिद्धान्तमुक्तावल्यां इयं कारिका विश्वनाथन्यायपञ्चारणैः प्रतिपादिता। उत्पन्नः को विनष्टः कः प्रश्नः इत्येव भाति, परन्तु तथा कः इति प्रश्नः न भवति। उत्पन्नः कः इत्युक्ते ककारः उत्पन्नः, विनष्टः कः, विनष्टः ककारः। उत्पत्तिविनाशौ ककारे प्रदर्शितौ भवतः इति चेत् उत्पत्तिः नाशश्च भवति चेत् नित्यत्वं कथं भवति इति प्रश्नः जायते। शब्दः नित्यः इति खलु भवद्भिः उच्यते। शब्दः नित्यः कथं भवति, उत्पत्तिविनाशो श्रूयते किल इति वदति चेत् ध्वनिगत उत्पत्त्यादिकं वर्णेषु आरोप्यते। ध्वनौ उत्पत्तिः अस्ति, ध्वनिः नश्यति। एवञ्च ध्वनौ विद्यमाना उत्पत्तिः, विद्यमानश्च नाशः वर्णेषु आरोप्यते। एवञ्च वर्णानाम् उत्पत्तिमत्वं नाशः वा नाङ्गीक्रियते। स्फोट एव कत्वादिना गत्वादिना च भिन्नः इति पक्षः भवति। इदानीम् अन्ते समापनीयं चेत् तर्हि स्फोटप्रभेदः इदं च प्रश्नः कथं भवति, स्फोटः किमर्थम् अङ्गीकार्यः इति प्रथमतः प्रश्नः कृतः। वर्णानां प्रत्येकं वाचकत्वं वा समुदितानां वाचकत्वं वा उभयथा अपि न सम्भवति। अतः वाचकः स्फोटः अङ्गीकार्यः, शक्याश्रयः स्फोटः इति सिद्धान्तः। तद् स्फोटः एकः वा भिन्नः वा इति प्रश्नः जातः। स्फोटः नित्यः, एकः, अखण्डः इत्युक्तम्। तत्र वाक्यस्फोटो अतिनिष्कर्षे तिष्ठति इति मतस्थितिः इति खलु इदानीं उक्तं मया। दीक्षितः वाक्यस्फोटो अतिनिष्कर्षे निष्ठति इति मतस्थितिः इति वक्तुं। तद् शब्दः स्फोटः अष्टविधः इति सामान्येन उक्तं। शब्दकौस्तुभेपि अयं विचारः प्रदर्शितः, भूषणसारेपि अयं विचारः प्रदर्शितः, मन्दूषायामप्यस्ति, वाक्यपदीयेऽप्यस्ति। सङ्ग्रहेण परिचयः कर्तव्यश्चेत् स्फोटः अष्टविधः। अष्टौ प्रकाराः के इति चेत् प्रथमतः वर्णस्फोटः, तदनन्तरं पदस्फोटः, अनन्तरं वाक्यस्फोटः। वर्णस्फोटः, पदस्फोटः, वाक्यस्फोटः इति त्रयः।
एवम् अखण्डपदस्फोटः अखण्डवाक्यस्फोटः इति द्वयम्। एवं पञ्च व्यक्तिस्फोटाः वर्णपदवाक्यभेदेन त्रयः अखण्डपदवाक्यभेदेन द्वौ एवं पञ्चस्फोटाः। तत्रापि वर्णजातिस्फोटः पदजातिस्फोटः वाक्यजातिस्फोटः इति त्रयः। आहत्य अष्टौ पक्षाः सिद्धान्तसिद्धाः इति वदन्ति। वर्णपदवाक्यभेदेन त्रयो जातिस्फोटाः व्यक्तिस्फोटाः पञ्च एवम् आहत्य अष्टौ स्फोटाः सिद्धान्तसिद्धाः। परमार्थतस्तु वाक्यस्फोटः अतिनिष्कर्षे तिष्ठति इति उक्तम्। वाक्यस्फोट एव मुख्यः, तस्यैव अर्थबोधकत्वात् तेनैव अर्थसमाप्तेश्च। तर्हि किमर्थम् एते अन्ये स्फोटाः उक्ताः? वर्णस्फोटः पदस्फोटः वाक्यस्फोटः इत्यादिकं किमर्थम् उक्तम्? अखण्डवाक्यस्फोटः इति एक एव उच्यताम् इति चेत् तथा न भवति। तद् ज्ञानार्थम् उपायतया एते स्फोटाः वर्णिताः। तत्र दृष्टान्तः प्रदर्शितः पंचकोशादिवत् तस्मात् कल्पनेशा समाश्रिता उपेय प्रतिपत्त्यर्थाः उपायाः अव्यवस्थिताः। वेदान्तेषु अन्नमयकोशः प्राणमयकोशः मनोमयकोशः विज्ञानमयकोशः आनन्दमयकोशः इति पञ्चकोशाः उत्पादिताः। अन्नमयकोशः इत्युक्ते स्थूलशरीरं, प्राणमयकोशः लिङ्गशरीरम्। एवं रीत्या अन्नमय प्राणमय मनोमय विज्ञानमय आनंदमय कोशाः पंच उत्पादिताः। तदनन्तरं ब्रह्मपुच्छं प्रतिष्ठा इति अन्तितः ब्रह्मणः स्वरूपं प्रदर्श्यते। एवं पंचकोशकल्पना यथा स्वीकृता तद्वदेव मुख्यस्य अखण्डवाक्यस्फोटस्य ज्ञानार्थम् उपायतया वर्णस्फोटः पदस्फोटः वाक्यस्फोटः इत्यादिकम् आदृतम् विवृतम् इति प्रक्रिया प्रदर्शिता। उपेय प्रतिपत्त्यर्थम् उपायाः प्रदर्श्यन्ते। असत्ये वर्त्मनि स्थित्वा ततः सत्यं समीहते इत्यपि भट्टोजीदीक्षितः लिखति। असत्ये वर्त्मनि स्थित्वा ततः सत्यं समीहते। सत्यं तु सत्यभूतस्तु स्फोटः अखण्डवाक्यस्फोटः। असत्ये वर्त्मनि स्थित्वा इत्युक्ते प्रक्रियादशायाम् अनेके मार्गाः आश्रियन्ते। एवं वर्णस्फोटः इत्यस्य अर्थः कः चेत् वर्णः नाम अक्षर इति कः अर्घः गकारः इत्येवं रीत्या तथा वर्णः न बोद्धव्यः। परन्तु तत्र वर्णपदेन प्रकृतिः प्रत्ययस्य गृह्यते। वर्णस्फोटः इत्यस्य प्रकृतिप्रत्ययौ तदर्थबोधकौ इत्यर्थः। प्रकृतिः अर्थबोधिका प्रत्ययः अर्थबोधकः इति अर्थः। एवञ्च प्रकृतिप्रत्यययोः तत्तदर्थबोधकत्वम् इति वर्णस्फोटवादिनाम् आशयः। तदा तत्र युक्तिः प्रदर्श्यते। लःकर्मणि च भावे च कर्मकेभ्यः इति सूत्रमस्ति। लकाराः कर्मणि कर्तरि च स्युः। एवञ्च कर्मबोधकः कर्तबोधकश्च लकारः भवति। अत्रापि रमणीयः विचारः कृतः। स्थानिनां वाचकत्वम् आदेशानां वा इति विचारः कृतः भूषणसारे। लकारस्य स्थाने तिप् प्रत्ययः आदेशः वर्तते खलु। तिप् सूत्रेण भवति इति रूपं वर्तते। भूधातोः लट् प्रत्ययः लकारस्य स्थाने तिप् आदेशः। एवञ्च तत्र भवति इत्यत्र ति इति अयं प्रत्ययः वाचको वा तस्य स्थानीभूतः लकारः वाचको वा इति विचारः कृतः। स्थानिनस्तु प्रयोगे न दृश्यन्ते, आदेशाः एव प्रयोगे दृश्यन्ते। परन्तु आदेशानां वाचकत्वं वा स्थानिनां वाचकत्वं वा इति विचारः तत्र कृतः। तत्र स्थानिनां वाचकत्वं लाघवात् स्वीक्रियताम् इति अन्येषां पूर्वपक्षः भवति। आदेशाः वाचकाः। तत्र युक्तिः प्रदर्शिता। व्यवस्थितेर्व्यवहृते स्तद्धे च न्यायतस्तथा किञ्च आख्यातेन शत्राब्जैर्नदेव स्मार्यते यदि कथं कर्तुरवाच्यत्ववाच्यत्वे तद्विभावय इत्यादि बहुविधः विचारः वर्तते। एकं तु संक्षेपेण परिचयार्थम् एकं पश्यामः। भू ल् इति वर्तते। लकारः स्थानी भवति। लकारस्य आदेशः भवति तिः। एवं रामः इत्यत्र रामशब्दात् सुप्रत्ययः भवति। तस्य विसर्गः आदेशः भवति। एवञ्च सुः वाचको वा विसर्गः वाचको वा। एवं लकारः वाचको वा तिप्रत्ययः वाचको वा इति विचारः।
तत्र सूत्रस्वारस्यं कुत्र अस्ति इत्युक्ते सौजसमौट्सूत्रेण वा तिब्दस्सूत्रेण वा आदेशाः विधीयन्ते। लक्कर्मणि च भावे चाकर्मकेभ्यः इति सूत्रं तु अर्थनिर्देशं करोति। स्थानिनां वाचकत्वं सूत्रस्वारस्यात् लभ्यते इति ते वदन्ति। परन्तु स्थानिनः अव्यवस्थिताः भवन्ति। अस्मिन् व्याकरणे स्थानितया लकाराः उक्ताः, व्याकरणान्तरे अन्ये उक्ताः भवेयुः। एवञ्च स्थानिनां व्यवस्था न भवति, व्यवहारेपि ते न परिदृश्यन्ते इति केवलं रीत्या दूषणानि उक्त्वा लकारः वाचको न भवति इत्युक्तम्। किञ्च भू ल् इत्येत लकारः वाचकश्चेत् लकारः अन्यत् सर्वत्रापि समानः खलु। लकारः लट् लिट् लुट् लुट् सर्वत्रापि लकारः वर्तते। एवञ्च विडद्रूपे वर्तमानप्रतीतिः, लट् रूपे परोक्षभूतप्रतीतिः इत्येवं भवति। तत्र सकारः तिप्रत्यया समभिव्याहारः कारणमिति चेत् समभिव्याहृताः वर्णाः वाचकाः वा वर्णसमभिव्याहारः वाचकः इति वा विचारः करणीयः। एवं विचारे पर्यवस्यति वर्णसमभिव्याहारः। तर्हि प्रकृतिः प्रत्ययः वाचकः इति भवति। तादृश वर्णानां वाचकत्वं खण्डयित्वा तदनन्तरं पदस्फोटं प्रदर्शयति दीक्षितः। तत्र समापयामि, अन्ते निमेषद्वये एव समाप्तिः क्रियते। तत्र वर्णानां वाचकत्वं नाङ्गीकरणीयं। रामः रामेण रामाय इत्यत्र प्रकृतिः कश्चिदर्थबोधकः, प्रत्ययस्य कस्य कस्य कियान् अर्थः इति ज्ञातुं न शक्यते इति कृत्वा तादृश अर्थबोधव्यवस्था विनिगमनासाधनार्थं पदमेव वाचकं भवति इति उक्तम्। तर्हि पदेपि सन्देहः अस्ति। हरे वेत्यादि दृष्ट्वा च वाक्यस्फोटं विनिश्चयम्। एवं वस्नसादाविव प्रकृतिप्रत्ययसम्मोहः इति दृश्यते। रामः इत्युक्ते रामशब्दः सुप्रत्ययः इति ज्ञातुं प्रभवामः। सर्वस्मिन् इत्यतु सर्वशब्दः अस्मिन् इति प्रत्ययः इति वक्तुं शक्यते। युष्मदस्मच्छब्दयोः वः लः इत्येते कियान् भागः प्रकृतिभूतः, कः प्रत्ययः इति प्रकृतिप्रत्ययोर्विभाग एव दुर्ज्ञेयः। वः नः इत्येवम् उच्यते चेत् प्रकृतिः कीदृशी प्रत्ययः कीदृशः इति ज्ञातुं न शक्यते। अतः पदस्फोटः अङ्गीकरणीयः, पदमेव वाचकं च स्वीकर्तव्यम्। हरे वा विष्णो वा इत्यादिषु पदविभागः कथं? हरे वा इति वा हरे अवा इति वा तत्र पदविभागः अपि दुर्ज्ञेयः भवति इति कृत्वा वाक्यमेव वाचकम् इति। एवञ्च अखण्डं वाक्यम् अखण्डार्थबोधकम्, अखण्डं वाक्यमेव बोधकं। तत्र शास्त्रप्रक्रिया निर्वाहार्थं वाक्ये पदानि प्रविभक्तानि, पदेषु प्रकृतिप्रत्ययविभागः कल्पितः, तत्र तत्तदर्थविभागोऽपि कल्पितः। एवञ्च प्रकृतिप्रत्ययविभागः तत्तदर्थविभागश्च सर्वोऽपि कल्पित एव, काल्पनिकः। परमार्थतस्तु स्फोट एव अर्थवान्। अखण्डं वाक्यं बोधकं। वाक्ये पदानि प्रविभज्य पदेषु प्रकृतिप्रत्ययविभागं कल्प्य शास्त्रप्रक्रिया निर्विधा भवति। पदे न वर्णा विद्यन्ते, वर्णेष्ववयवा न च, वाक्यात् पदानाम् अत्यन्तं प्रविवेको न कश्चन इति हरिग्रन्थे बहुधा दृश्यते। एवञ्च महान् विचारः अयम् अस्ति। अष्टविधस्फोटाः यद्यपि प्रदर्शिताः, तत्रापि व्यक्तिस्फोटापेक्षया जातिस्फोटे लाघवम् इति शक्यत्वैव शक्तत्वे जातेर्लाघवमीक्ष्यताम् इति युक्तिः प्रदर्शिता। अयं सर्वोऽपि विचारः अखण्डवाक्यस्फोटे पर्यवस्यति। अखण्डवाक्यस्फोट एव ब्रह्मात्मकः सर्वजगदुपादानभूतः स्फोटरूपः। अत एव तादृश ब्रह्मनमस्कारः श्रीलक्ष्मीरमणं नवमि गौरीरमणरूपं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते इति अर्धश्लोके उपसंहृतः। अतः ब्रह्म सर्वजगदुपादानं स्फोटाख्यं ब्रह्म वर्तते अर्धभावेन। तादृशस्फोटस्य ग्रहणे हेतुः वै प्राकृतध्वनिः, वृत्तिभेदे वैकृतध्वनिः। ध्वनिकृतवैजात्यं स्फोटेषु आरोप्यते। स्फोटस्य एकत्वेपि भिन्नभिन्नतया ज्ञानं भवति। स्फोट एव अर्थबोधकः। तादृशबोधार्थं व्याकरणशास्त्रम् अवश्यम् आदर्तव्यम्। एवम् अन्तितः कृत्वा अस्य व्याकरणस्य एकशब्दः सम्यक् ज्ञातः सुप्रयुक्तः स्वर्गे लोके कामधुग्भवति इति स्वर्गरूपप्रयोजनवत्वं प्रदर्शितम्। एवञ्च इदमाद्यं पदस्थानं सिद्धिसोपानपर्वणाम् अत्र अतीतविपर्यासः केवलामनुपश्यति, तद्वारमपवर्गस्य वाङ्मलानां चिकित्सितम् इत्यादि श्लोकेषु अपवर्गप्रयोजनवत्वं सिद्ध्यति। एवञ्च व्याकरणाध्ययनस्य स्वर्गः अपवर्गः अपि प्रयोजनं भवतः। एवञ्च स्वर्गापवर्गसाधनत्वेन इदं शास्त्रं दर्शनत्वेनापि कथयितुं शक्नुमः। एवञ्च दर्शनेषु सर्वेषु
उत्तमं दर्शनं व्याकरणदर्शनं भवति। षडङ्गेषु व्याकरणं प्रधानं भवति, वेदाङ्गेषु प्रधानं भवति, उत्तमं च शास्त्रं भवति। प्राणादं पाणिनीयं सर्वशास्त्रोपकारकम् इति सर्वशास्त्र उपकारकम् इदं शास्त्रं। तत्र व्याकरणे श्रमः कर्तव्यः। करणवेलायां ग्रन्थाः अध्येतव्याः। तत्रापि भट्टोजीदीक्षितः महान् वैयाकरणः। तेन निर्मिता कौमुदी एव इदानीं सर्वत्र प्रचारिता वर्तते। काशिकावृत्तेः पठनपाठशास्त्रेषु प्रचारः दोराभासः। कौमुदी निर्माण अनन्तरं तेषां सर्वेषां वैयाकरणानां प्रथा अपगता। अतः कौमुदी यदि कंठस्था वृथा भाष्यपरिश्रमः, कौमुदी यदि अकण्ठस्था वृथा भाष्यपरिश्रमः, तादृशी प्रसिद्धिः जाता। तादृश कौमुदीकार्येणैव कौमुदी व्याख्या प्रौढमनोरमा निर्मिता। तदनन्तरं हरिदीक्षितेन शब्दरत्नग्रन्थः निर्मितः इति तादृश मनोरमा शब्दरत्ने अनुसृत्य शब्दविचारः भवद्भिः पक्ष्यते इति चेत् महान् आनन्दः। अस्मिन् सत्रे व्याकरणस्य परिचयः, व्याकरणस्य वैशिष्ट्यं, व्याकरणस्य सार्थक्यम् इत्यादिकं ज्ञात्वा भवन्तः सर्वेपि व्याकरणे कृतश्रमाः बहुविधप्रयोजनानि बहुविधश्रेयांसि च प्राप्नुयुः इति आशासामः। अहं निर्वाहकेभ्यः इष्टकान्तपाण्डे प्रभृतिभ्यः विद्वद्वर्येभ्यः कृतज्ञतां निवेदयामि। महान् अवकाशः प्रदत्तः, अस्य अवकाशस्य अहं सर्वथा कृतज्ञो भवामि। अनन्तरम् एकाधिभावविषये श्वः यदि सति सम्भवे विचारः कर्तुं शक्यते। परन्तु सर्वेभ्यः कुलपतिवर्येभ्यः अनन्तरं कार्यनिर्वाहकेभ्यः विद्वद्वर्येभ्यः सर्वेभ्यश्च विशेष्य श्रोतृभ्यः भवद्भ्यः सर्वेभ्यश्चापि कृतज्ञताः निवेद्यन्ते। अतः नचिकेतसं विना यमधर्मराजः उपनिषद्विद्यां न प्रस्तौति। अतः अस्माकं सम्प्रदाये वर्तते ब्रह्मविद्याचार्याय वैवस्वताय नचिकेतसे च इति नमस्कारः क्रियते। अतः छात्राः अपि नितराम् अभिनन्दनीयाः। इदानीन्तने काले शास्त्राध्ययनं विरलं भवति। भवन्तः शास्त्राध्ययने उत्सुकाः अत्र आगत्य शस्त्रे भागग्राहिणः भवन्ति इति नितराम् अभिनन्दनीयाः भवन्ति। सर्वथा श्रेयःप्राप्तिर्भवतु इति परमशिवं प्रार्थयामि। पूज्यानां आचार्याणां व्याख्यानेन वयं धन्याः अभूम। भवद्भिः सर्वं शास्त्रं निगदितं, न किमपि अवशिष्टम्। अतः पूज्याः आचार्याः सर्वदा अस्माभिः प्रणम्यन्ते। अत्र केचन विशिष्टाः आचार्याः उपस्थिताः सन्ति। श्रोतुं पुनश्च भवन्तः ये इदानीं शृण्वन्तः आसन् आचार्याः प्रोफेसर् श्रीधर मिश्र महोदयाः इमे जम्मू परिसरे निदेशकपदम् अलङ्कुर्वाणाः सन्ति। अथ च अत्र व्याख्यातृरूपेण पाठयितुं समागताः सन्ति। अद्य आचार्याणां पाठः प्रवर्तिष्यते। अथ च प्रोफेसर् नीरज भार्गव महोदयाः तत्र पश्चिमबङ्गे बेलूरु मठे अध्यापयन्तः सन्ति। इमे अपि अत्र वर्गे अध्यापयितुं समागताः वर्तन्ते। भवतां व्याख्यानेन वयं निश्चप्रचं धन्याः अभूम। अहम् इतोपि औपचारिकं धन्यवादं विज्ञापयितुम् अस्माकं विभागस्य सहायकाचार्यां किरण ईजी महोदयां प्रार्थये। अधिगच्छति शास्त्रार्थः स्मरति श्रद्धाति च यत्कृपालेशतस्तस्मै नमोऽस्तु गुरवे सदा। नमः आचार्येभ्यः। व्याकरणशास्त्र प्रशिक्षण संवर्गे दशमदिवसस्य प्रथमसत्रे आचार्याणां गोपालकृष्ण शास्त्री वर्याणां विशिष्टं व्याख्यानम् अभूत्। अतः तेभ्यः धन्यवाद ज्ञापनार्थम् उपस्थिताः अहं स्वयमेव धन्या। आचार्याणां वैदुष्यपूर्णं किञ्च छात्राणां स्तरम् अवलम्ब्य विस्तृतं सरलं च व्याख्यानं श्रुत्वा वयं सर्वे अपि अनुगृहीताः उपकृताश्च स्मः। आचार्येभ्यः कार्यक्रमपक्षतः परिसरपक्षतः मदपक्षतश्च नमांसि धन्यवादांश्च वितीर्य भवामि। एवमेव येषां व्याख्यानम् अनन्तरं भविष्यति तादृशाः आचार्याः मम गुरवः आचार्य श्रीधरमिश्र महोदयाः तेभ्यः अपि च श्वः प्रभृति आरभ्य येषां व्याख्यानं भविष्यति आचार्याः नीरज भार्गव महोदयाः तेभ्यः अपि च कार्यक्रमसंयोजकाः तेभ्यः विष्णुकान्त पाण्डे महोदयेभ्योऽपि नमः पुरस्सरं धन्यवादान् वितीर्य भवामि। एवमेव सञ्चालकाय
अध्येतेभ्यः छात्रेभ्यश्च धन्यवादान् विज्ञापयामि। धन्यवादः। श्वः अपि दशवादने सपाददशवादने आचार्याणां गोपालकृष्णशास्त्रीवर्याणां व्याख्यानम् ऑनलाइन माध्यमेन भविष्यति। धन्यवादाः पूज्य। धन्यवादाः सर्वेभ्यः नमांसि। किञ्चित् जलं